नमो नमः। केंद्रीय संस्कृत विश्वविद्यालयः तस्य एतत् अनौपचारिक संस्कृत शिक्षण केंद्र एतस्य संस्कृत भाषा दक्षता पाठ्यक्रम वर्गः अत्र भवतां सर्वेषां हार्दं स्वागतम्। मम ध्वनिः स्पष्टः अस्ति खलु? आम् आम् धन्यवादः। अस्ति। संस्कृत भाषा दक्षता पाठ्यक्रम वर्गः अत्र दक्षता पाठ्यक्रमस्य व्यवहार प्रदीपः पुस्तकम्। एतस्य पुस्तकस्य द्वितीयः स्तबकः प्रथमः पाठः। पाठ्यबिन्दुः द्वितीया विभक्तिः। पाठ्यबिन्दुः द्वितीया विभक्तिः। वयं द्वितीया विभक्त्याः उपस्थापनं पठितवन्तः। अधुना वयं द्वितीया विभक्त्याः पाठं पठामः। भवन्तः सर्वे द्वितीया विभक्त्याः अभ्यासं लिखितवन्तः वा? आम् अजन्त, हलन्त, पुल्लिंग शब्दाः, स्त्रीलिंग शब्दाः, नपुंसकलिंग शब्दाः एतेषाम् अभ्यासकार्यं लिखितवन्तः सर्वे? आम् आम् स्मरणम् अस्ति? पृच्छामि वा? अजन्त पुल्लिंग शब्दः कः वदति? अजन्त पुल्लिंग शब्दस्य एकस्य शब्दस्य प्रथमा विभक्त्याः तथा द्वितीया विभक्त्याः रूपाणि। एकम् अजन्त पुल्लिंग शब्दं, स्त्रीलिंग शब्दं, नपुंसकलिंग शब्दं। अहं वदामि सीताबेन। हाँ, सीताबेन स्वागतम्। कवि पुल्लिंग शब्दः, अजंत पुल्लिंग शब्दः। कविः, कवि, कवयः, कविं, कव, कवि, कवीन्। सुंदरं, बहु उत्तमं। द्वितीया। हाँ, द्वितीया। इतोपि नूतनः शब्दः, इकारान्त पुल्लिंग शब्दः अभवत्। इतोपि अन्यः शब्दः प्रथमा द्वितीया विभक्तिः। कः वदति? शीघ्रं। वदामि। रेखा। हाँ, रेखा पटेल महोदय स्वागतम्। कपि शब्द पुल्लिंग प्रथमा इकारान्त, विभक्ति इकारान्तः अभवत्, इकारान्तः अभवत् नूतन। नूतन गुरु उकारांत। सत्य। उकारांत गुरु शब्दस्य प्रथमा विभक्ति गुरुः, गुरु, गुरवः। द्वितीया विभक्ति गुरुं, गुरु, गुरवः, गुरुन्, गुरुं, गुरु, गुरून्। द्वितीया। सुंदरं, बहु उत्तमम्। इकारान्त उकारान्त अभवत्। इतोपि नूतनः शब्दः कः वदति? नकारान्त वदामि। आम्, वदतु, चलतु। ऋकारान्त पुल्लिङ्गं कोऽपि वदति वा? अहं वदामि। वदतु श्वेता महोदय। ऋकारान्त पुल्लिङ्ग शब्दः। पिता, पितृशब्दः ऋकारान्तः। प्रातिपदिकं पितृ। प्रथमा विभक्ति पिता, पितरौ, पितरः। प्रथमा पितर, पितरं, पितरौ, पितॄन्। द्वितीया। सुंदरं, सुंदरं, बहु उत्तमं। हाँ, अग्रे नकारान्त। वदतु। स्वागतं, वदतु। धीमान्, धीमत् शब्दः तकारान्त पुल्लिंग शब्दः। धीमान्, धीमन्तौ, धीमन्तः प्रथमा। धीमन्तं, धीमन्तौ, धीमतः द्वितीया। सुंदरं, बहु उत्तमं। धन्यवादः। अग्रे इतोपि द्वितीयः कोऽपि शब्दः, अन्यः शब्दः? ओकारांत शब्द गो, स्वागत। गो प्रथमा गौः, स्वागतम्। गावो, गावः। द्वितीया
गां गावो गाः समीचीनम्। इतोपि नूतनः कोऽपि शब्दः द्वितीया विभक्तिः प्रथमा द्वितीया स्त्रीलिङ्गशब्देषु स्त्रीलिंग शब्देषु इकारांत स्त्रीलिंग मति स्वागतम्। मतिः मति मतयः द्वितीया विभक्ति मतिं मति मतिः मतिः सुन्दरम्। द्वितीया विभक्त्याः प्रयोगं कृत्वा वाक्यं वक्तुं शक्नोति वा स्त्रीलिङ्गशब्दः? द्वितीया विभक्ति अहं थोड़ी वदामि हिंट महोदय। देनी पड़ेगी। हाँ, श्वेता महोदया वदतु। स्वागतं, चिन्ता मास्तु। अहं मातरं वन्दामि। सुन्दरम्। इतोपि भक्तः नदीं पूजयति। सुन्दरम्। इतोपि इतोपि अहं मातरं वन्दे। वन्द धातुः आत्मनेपदी अस्ति। वन्दति वन्दतः वन्दन्ति न। वन्दते वन्देते वन्दन्ते। वन्दे होगा महोदय। अहं वन्दे मातरं वन्दे। आवां वन्दावहे वयं वन्दामहे। समीचीनम्। अग्रे अस्तु। एतेषां द्वितीया विभक्ति युक्तपदानां प्रयोगः अस्ति अग्रिमपाठे। वयं पाठं पठामः। भवन्तः सर्वे कदापि विद्यालयं गतवन्तः वा? भवन्तः विद्यालयं गच्छन्ति। किमर्थं गच्छन्ति? पठितुम् अध्ययनं कर्तुम्। अध्ययनार्थं गच्छन्ति। सम्यक्, पठनार्थं। तत्र किं पठन्ति? विद्यालयं गच्छन्ति, किं पठन्ति? भिन्नं भिन्नं विषयं पठति। भिन्नं भिन्नं विषयं पठामः। विषयस्य व्याकरणं भिन्नं भिन्नं विषयं। विषयस्य लेखनं कुत्र भवति? विषयः कस्मिन् भवति? पुस्तके भवति। सम्यक्। तर्हि तानि पुस्तकानि पुस्तकस्य आपणे मिलन्ति। कुत्र मिलन्ति? ज्ञानस्य साधनमस्ति पुस्तकं। ज्ञानं पुस्तके निहितं भवति। ज्ञानं मस्तके आगच्छति। तस्य माध्यमम् एकं माध्यमं पुस्तकम् अपि अस्ति। प्राचीनकाले गुरुः मुखेन वदति, शिष्यः कर्णाभ्यां शृणोति। गुरुः मुखेन वदति, शिष्यः कर्णाभ्यां शृणोति, अवगच्छति, स्मरणं। समयः गच्छति, स्मरणशक्तिः न्यूनः भवति। सांसारिक विस्तारः अधिकः भवति। अतः सांसारिककार्यस्य प्रकल्पः अधिकः भवति। स्मरणशक्तिः क्षीणा भवति। स्मरणशक्तिः क्षीणा भवति। अतः पुस्तकानाम् आविष्कारः भवति। ज्ञानस्य संग्रहणार्थं सञ्चयार्थं कस्य आविष्कारः भवति? पुस्तकानां। पुस्तकानि पुस्तक आपणे भवन्ति। पुस्तक आपणे मिलन्ति। पुस्तकानि कुत्र मिलन्ति? पुस्तक आपणे मिलन्ति। तर्हि तानि पुस्तकानि क्रेतुं छात्राः पुस्तक आपणं गच्छन्ति। तानि पुस्तकानि पुस्तकालये अपि भवन्ति। तानि पुस्तकानि पुस्तकालये अपि भवन्ति। पुस्तकालयं छात्राः गच्छन्ति। किन्तु इतोपि देशस्य, विदेशस्य, स्वप्रदेशस्य
अन्यप्रदेशस्य अस्माकं भाषायाः भिन्न भिन्न अन्यभाषाणां च पुस्तकानि यदि आवश्यकानि तर्हि सर्वाणि पुस्तकानि एकस्मिन् आपणे मेलितुं शक्यन्ते वा? सम्भवम् अस्ति वा? न नास्ति। तर्हि तानि पुस्तकानि यदि प्राप्तव्यानि, तानि पुस्तकानि यदि द्रष्टव्यानि, तर्हि तानि पुस्तकानि द्रष्टुं वयं कुत्र गच्छामः? कुत्र गन्तुं शक्यते? पुस्तकालये हाँ, ग्रंथालये पुस्तकालये ग्रंथालये एतादृशी बहूनि पुस्तकानि यदि आवश्यकानि द्रष्टुम् इच्छामः तर्हि तानि पुस्तकानि एकस्मिन् स्थाने मेलितुं न शक्यते। तानि पुस्तकानि एकस्मिन् स्थाने स्वीकर्तुम् अथवा द्रष्टुं कदाचित् कदाचित् वर्षे एकवारं द्विवारं वा पुस्तकप्रदर्शिनीनाम् आयोजनं भवति। छात्राः पुस्तकानां परिचयं प्राप्नुवन्तु, देशस्य नागरिकाः अपि पुस्तकानां विषये जानीयुः इति विषयं मनसि स्वीकृत्य विविधस्तरे पुस्तकविपणीनां पुस्तकप्रदर्शनीनाम् आयोजनं भवति। नगरस्थाने पुस्तकप्रदर्शनी सम्भवति, ग्रामस्थाने भवति, तालुका अथवा राज्यस्तरे अपि पुस्तकानां प्रदर्शनी भवति। किन्तु एतादृशी पुस्तकप्रदर्शनी भवति बहु लघु आकारस्य। एवमेव देशे तथा विदेशे अनेके प्रकाशकाः पुस्तकानि अनेकेषां विषयाणां पुस्तकानि प्रकाशयन्ति। तानि सर्वाणि पुस्तकानि यदि वयम् एकत्र एकस्मिन् स्थाने द्रष्टुम् इच्छामः, तेषां परिचयं प्राप्तुम् इच्छामः, तानि पुस्तकानि यदि वयं क्रेतुम् इच्छामः तर्हि एकं स्थानम् अस्माकं देशे भवति विश्व पुस्तक प्रदर्शनी। का पुस्तक प्रदर्शनी? विश्व पुस्तक प्रदर्शनी। विश्व पुस्तक प्रदर्शनी। विश्वस्तरीय पुस्तकानाम् अत्र प्रदर्शनी भवति। जनाः द्रष्टुं शक्नुवन्ति, जनाः पठितुं शक्नुवन्ति, आवश्यकता अस्ति तर्हि जनाः क्रेतुम् अपि शक्नुवन्ति। तादृशानां पुस्तकानां प्रदर्शनी देहली नगरे, भारतस्य राजधानी देहली नगरे प्रगति मैदान इति एकं स्थानमस्ति, प्रायः तत्र आयोजनं भवति। तर्हि तस्याः प्रदर्शिन्याः विषये एकं पाठं पठितुम् इच्छामः वा? पुस्तकप्रदर्शिनी कथं भवति, तत्र किं किं पुस्तकं मिलति इति लघु एकं संवादं, लघ्वीम् एकां चर्चां, लघुम् एकं विषयप्रतिपादनम्, एकं लघुं यात्रावृत्तान्तं भवन्तः श्रोतुम् अथवा पठितुम् इच्छन्ति वा? आम्। आम्। तर्हि आगच्छन्तु, वयं व्यवहारप्रदीपः पुस्तकस्य द्वितीयस्तबकस्य प्रथमपाठस्य अन्ते एकं पाठं पठामः। पाठस्य नाम अस्ति विश्व पुस्तक प्रदर्शनी। पाठस्य नाम किम् अस्ति? विश्व पुस्तक प्रदर्शनी। पृष्ठ संख्या 13+100। एतं पाठं कः पठति अस्मासु? अहं पठामि। नाम किम्? मुक्ता महोदय, स्वागतं, पठतु। पृष्ठसङ्ख्या 13+100। द्वितीया विभक्तिः। विश्वपुस्तकप्रदर्शनी। विद्यां विना मनुष्यः पशुसदृशः भवति। विद्याभ्यासाय पुस्तकानां महती आवश्यकता वर्तते।
विश्वस्य प्रायः सर्वासु भाषासु पुस्तकानि लिखितानि सन्ति। बहविभिः भाषाभिः निबद्धानि बहूनां देशानां पुस्तकानि एकत्र द्रष्टुं क्रेतुं च प्रतिवर्षं नवदेहल्यां विश्वपुस्तकप्रदर्शनी आयोजिता भवति। अहं गतमासे नवदिल्लीं गतवान्। मम शिक्षिका माता च तत्र गतवत्यौ। वयं तत्र विश्वपुस्तकप्रदर्शनीं द्रष्टुं गतवन्तः। अहं तां महानगरीं प्रथमवारं गतवान् आसम्। न केवलं भारतात् अपि तु विश्वस्य नैकेभ्यः देशेभ्यः जनाः इमां पुस्तकप्रदर्शनीं द्रष्टुम् आगतवन्तः। ते पुस्तकविक्रेतॄन् परितः समवेताः सन्ताः भारतीयभाषाभिः वैदेशिकभाषाभिश्च रचितानि पुस्तकानि क्रीणन्ति स्म। तत्र द्वौ संस्कृतपुस्तकविक्रेतारौ आस्ताम्। तौ निकषा अपि बहवः जनाः आसन्। अहमपि तत्र गन्तुं शिक्षिकां मातरं च उक्तवान्। मम शिक्षयित्री एकाम् अष्टाध्यायीं क्रीतवती। तत्र स्थापितयोः अन्ययोः द्वयोः पुस्तकयोः बृहतीम् आकृतिं दृष्ट्वा तद्विषये पुस्तकविक्रेतारम् अहम् अपृच्छम्। तयोः पुस्तकयोः नाम अपि ज्ञातुम् इष्टवान्। सुन्दरं, बहु उत्तमम्, अभिनन्दनं मुक्ता महोदय, बहु उत्तमं पठितवती। धन्यवाद महोदय। स्वागतम्। अग्रे कः पठति? अहं नाम अपर्णा महोदय। स्वागतम्। पश्यन्तु, भवन्तः पाठं पठन्ति। अत्र एका छात्रा अथवा एकः छात्रः पठति, किन्तु सर्वे अपि मौनं मा तिष्ठन्तु। स्वस्थाने सर्वे अपि पठन्ति खलु? अहं प्रतिवारं स्मारयामि। अहं स्मरणं न कारयामि तदापि भवतां कर्तव्यमस्ति वयं स्वयं स्वस्थाने पठामः। अपि च पठामः तदा द्वितीया विभक्त्याः किं पदम् आगच्छति तदपि वयं मनसि चिन्तयामः। केवलं द्वितीया विभक्तिपदम् इति तु निर्देशः अत्र अस्ति स्थूलाक्षरेण लिखितं, किन्तु अजन्त पुल्लिङ्गम् अस्ति, हलन्त पुल्लिङ्गं वा, अजन्त हलन्त स्त्रीलिङ्गम् अस्ति वा, अजन्त हलन्त नपुंसकलिङ्गम्, एतस्यापि निर्णयं मनसि तत्कालं कुर्वन्तु। माइंड एक्टिवेट करोतु। तेन सह एव वचनं किं, प्रथम एकवचनं द्विवचनं वा बहुवचनं, एतत् सर्वमपि यदापि शब्दः आगच्छति तयोः पुस्तकानि पठन्तु। तयोः पुस्तकानि, पुस्तकानि इति पदमागतं तर्हि अकारान्त नपुंसकलिङ्ग प्रथमा बहुवचनम् अथवा द्वितीया बहुवचनं तत्कालं मनसि आगच्छतु, क्लिक् भवतु। संस्कृतं संस्कृतिं च निन्दतः जनान्, संस्कृतं द्वितीया एकवचनं नपुंसकलिङ्ग, संस्कृतिम् इकारान्त स्त्रीलिंग शब्द द्वितीया एकवचनं, निन्दतः जनान्, निन्दतः निन्दन् निन्दन्तौ निन्दन्तः, निन्दन्तं निन्दतौ निन्दतः, ओ द्वितीया बहुवचनम् अस्ति शत्रुप्रत्ययान्तं, पुल्लिङ्गे द्वितीया बहुवचनं तकारान्त पुल्लिङ्ग, जनान् पुल्लिङ्ग शब्द अजन्त पुल्लिङ्ग द्वितीया बहुवचनं, एवं तत्कालं मनसि क्लिक् भवतु। एतत् सर्वम् अभ्यासेन साधितं भवति। वयं मनः आदिशाम, मन को हम आदेश दे। अस्तु, एतत् सर्वमपि यदा पाठं पठामः तदा किंचित किंचित अभ्यासं वर्धयन्तु। यहीं से आपके अभ्यास की शुरुआत होती है, प्रारंभः भवति। अनुवर्तयतु अपर्णा महोदय। आम्, श्रीमद्भागवतम् अत्र भागद्वये अस्ति इति पुस्तकविक्रेता माम् उक्तवान्। अहं श्रीमद्भागवतं क्रेतुं मातरं प्रेरितवान्। माता तं ग्रन्थं क्रीतवती। मम शिक्षिका गङ्गावतरणचम्पूम् अपि क्रीतवती। संस्कृतपुस्तकापणस्य पार्श्वे हिन्दीपुस्तकापणः आसीत्।
तस्य पार्श्वे च आङ्ग्लपुस्तकापणः। तौ आपणौ परितः महान् जनसम्मर्दः आसीत्। तत्र मम शिक्षिका माम् उपदिष्टवती। जनाः हिन्दीम् आङ्ग्लं च प्रकाम वदन्तु, तयोः पुस्तकानि अपि पठन्तु, परन्तु अस्माकं मूलभाषां संस्कृतं भारतीयां संस्कृतिं च न विस्मरन्तु। संस्कृतिं च निन्दतः जनान् धिक् इति सा संस्कृतविरोधिनः जनान् भर्त्सितवती अपि। ततः वयं हिन्दीपुस्तकापणं गतवन्तः। अहं रामायणीं कथाम् आधृत्य तुलसीदासेन विरचितं रामचरितमानसं क्रेतुम् ऐच्छम्, परन्तु तत् पुस्तकं तत्र नासीत्। अतः प्रेमचन्दस्य 2 उपन्यासौ क्रीत्वा वयम् आङ्ग्लपुस्तकापणं गतवन्तः। मम माता भगिन्याः कृते 3 आङ्ग्लपुस्तकानि क्रीतवती। पुस्तकप्रदर्शनीम् उभयतः विपणी आस्ताम्। वयम् उभे अपि विपणी गत्वा ततः विविधवस्तूनि च क्रीत्वा अतिथिगृहं प्रत्यागतवन्तः। सुन्दरं, बहु उत्तमं, समीचीनं पठितवती भवती अपि, अभिनन्दनानि। पुस्तकं पुस्तकं पुस्तकशब्दः कीदृशः? पुल्लिङ्ग, स्त्रीलिङ्ग, नपुंसकलिङ्गः? विश्वशब्दः पुल्लिङ्गे अथवा स्त्रीलिङ्गे इति जानन्ति वा? पुल्लिङ्गे। विश्वशब्दः नपुंसकलिङ्गे, विश्वं, विश्वे, विश्वानि। ओके। किंतु विश्व शब्द द्विविधः। विश्व शब्द के 2 अर्थ होते हैं। एक विश्व शब्द सर्वनाम शब्द, एक विश्व शब्द सर्वनाम। सर्वनाम शब्द भवति तर्हि 3 लिंगेषु अपि भवति। विश्व का अर्थ है सब। यदि विश्व शब्द सर्वनाम अस्ति तर्हि तस्य अर्थः भवति सर्व। एकं मंत्रं वयं शृणुमः कदाचित्, विश्वानि देव सवितर दुरितानि परासुव। विश्वानि देव सवितर दुरितानि, विश्वानि दुरितानि, विश्वानि अर्थात् सर्वाणि। विश्वः, अत्र विश्वः सर्वः, विश्वा सर्वा, विश्वं सर्वम् इति 3 लिंगेषु अपि प्रयोगः भवति। किन्तु तस्य अत्र प्रयोगः नास्ति सर्वनाम शब्दस्य। अत्र द्वितीयः विश्व शब्द अस्ति। विश्व शब्द नपुंसकलिङ्गे। विश्वम् इत्युक्ते संसारः, सृष्टिः, ब्रह्माण्डं, जगत्। जगत् शब्दः नपुंसकलिङ्गे, एवमेव विश्व शब्द अपि नपुंसकलिङ्गे। किन्तु अत्र विश्व शब्द अपि अस्ति, पुस्तक शब्द अपि अस्ति नपुंसकलिङ्गे। अन्तिमः शब्द अस्ति प्रदर्शनी। प्रदर्शनी शब्द कस्य लिङ्गस्य? इकारान्त स्त्रीलिंग। हाँ, तर्हि अत्र शब्दत्रयं मिलित्वा विश्व, पुस्तक, प्रदर्शनी इति शब्दत्रयं मिलित्वा एकः शब्दः अस्ति विश्व पुस्तक प्रदर्शनी। अधुना एषः शब्दः पुल्लिङ्गे, स्त्रीलिङ्गे अथवा नपुंसकलिङ्गे, एतं निर्णयं वयं पश्यामः। अत्र विश्व शब्दस्य भिन्नं लिङ्गं नास्ति, पुस्तक शब्दस्य भिन्नं लिङ्गं नास्ति, प्रदर्शनी शब्दस्य भिन्नं लिङ्गं नास्ति। विश्व पुस्तक प्रदर्शनी इति एकः स्वतन्त्रः शब्दः, नूतनः शब्दः। तर्हि एषः शब्दः ईकारान्त स्त्रीलिङ्ग प्रथमा एकवचनान्तः। एषः शब्दः किं लिङ्गः? विश्व पुस्तक प्रदर्शनी किं लिङ्गः शब्दः? इकारान्त स्त्रीलिंग। इकारान्त स्त्रीलिंग प्रथमा एकवचनम्। एकारान्त स्त्रीलिंग शब्दः, तस्य प्रथमा विभक्त्याः एकवचनम्। अतः अत्र विश्व शब्दस्य भिन्नं लिङ्गं, पुस्तक शब्दस्य भिन्नं लिङ्गम् इति नास्ति। अत्र शब्दत्रयस्य मेलनम अस्ति। 3 शब्दों को मिलकर के एक शब्द बना है, तो यहाँ पर मिलने की जो प्रक्रिया है उसको समास कहते हैं। 3 शब्दों का जब मेलन होता है, 2 शब्दों का मेलन होता है, उस मिलाने की प्रक्रिया को कहीं पर संधि कहा जाता है, कहीं पर समास। तो जो अक्षर मिलते हैं उनको मिलाने की प्रक्रिया होती है, उसको संधि कहते हैं।
दो या उससे अधिक शब्द जब मिलते हैं तो उसको कहते हैं समास। तो जब इस पूरे शब्द को हम अलग करेंगे, एनालिसिस करेंगे, इस शब्द को विश्लेषण करेंगे तो क्या बनेगा? विश्वस्य पुस्तकानां प्रदर्शनी। विश्वस्य पुस्तकानां प्रदर्शनी। यदि इस अर्थ को आप समझ लेते हैं तो पूरे शब्द का अर्थ समझ में आ जाएगा। संपूर्ण विश्वस्य यावन्ति पुस्तकानि सन्ति, संपूर्णे विश्वे यावन्ति पुस्तकानि सन्ति, विश्वस्य सर्वासाम अथवा अधिकतम पुस्तकानां प्रदर्शनी, विश्व पुस्तक प्रदर्शनी। अर्थः स्पष्टः खलु अधुना? आम्। विश्व पुस्तक प्रदर्शनी। विश्लेषणं किं भवति? विच्छेदः। समास विग्रहः किं भवति? विश्वस्य प्रदर्शनी। विश्वस्य पुस्तकानां प्रदर्शिनी। प्रदर्शनी शब्द द्विविधः अस्ति। प्रदर्शनी अपि अस्ति, प्रदर्शिनी अपि अस्ति। अत्र प्रदर्शनी इति शब्दः। सम्यक्। तर्हि विश्वपुस्तकप्रदर्शिन्याः आवश्यकता का अस्ति इति वयम् अत्र पाठे पठामः। तत्र किं किं भवति, कथं भवति इति। एतस्य पाठस्य एकः लेखकः अस्ति। सः स्वस्य यात्रावृत्तान्तं पाठे वदति। प्रथमं तु पुस्तकानाम् आवश्यकता का अस्ति, पुस्तके किं भवति इति सूचयति। अग्रे सः पुस्तकप्रदर्शनी विषये वदति। विद्या, अस्माकं जीवने विद्यायाः महत्त्वम् अस्ति, अतः सः विद्यायाः महत्त्वं प्रतिपादयति। पश्यन्तु, द्वितीया विभक्ति अस्ति तर्हि किमर्थम् अस्ति? वयं नियमान् पठितवन्तः, स्मरन्ति खलु नियमान्? अत्र पश्यन्तु, किमर्थं द्वितीया विभक्ति इति कारणम् अहं प्रक्ष्यामि। विना योगे द्वितीया। वाक्यं वदामि। विद्यां विना मनुष्यः पशुसदृशः भवति। सुन्दरं। विद्यां विना मनुष्यः पशुसदृशः भवति। अत्र द्वितीया विभक्ति कुत्र अस्ति? विद्यां। तर्हि अत्र कर्म अर्थे अस्ति अथवा भिन्न अर्थे? विना योगे विद्यां। विना योगे। तर्हि कर्म अर्थे अस्ति तर्हि कर्म विभक्तिः। विना शब्द अस्ति तर्हि विना उपपद विभक्ति। विना अर्थे अथवा बिना योगे, योग मतलब उस शब्द का प्रयोग होने पर, योग प्रयोग, बिना प्रयोगे द्वितीया अस्ति, बिना योगे द्वितीया। अस्तु। विद्याभ्यासाय पुस्तकानां महती आवश्यकता वर्तते। अत्रापि बहव्यः विभक्तयः सन्ति। ताः विभक्तिः अहम् अधुना बहु विशेषेण न पृच्छामि, किन्तु सामान्यः परिचयः आवश्यकः। विद्याभ्यासाय विभक्तिं स्मरन्ति वा? का विभक्ति इति? एकवचन। चतुर्थी। पुस्तकानां द्वितीया षष्ठी बहुवचनं। द्वितीया एकवचनं। षष्ठी बहुवचनं। षष्ठी बहुवचनं। पुस्तकस्य, पुस्तकयोः, पुस्तकानां। महती का विभक्तिः? महती विशेषण है। का विभक्तिः? प्रथमा एकवचनम्। आवश्यकता आवश्यक वो तीनों लिंग में चलता है ना, आवश्यक, आवश्यकी, आवश्यक चलता है, लेकिन अत्र का विभक्ति किम लिंगम? प्रथमा एकवचन। स्त्रीलिंग प्रथमा एकवचन। स्त्रीलिंगे, हाँ, प्रथमा एकवचन स्त्रीलिंगे प्रथमा एकवचन। समीचीनम्। अस्तु। एवं प्रत्येकं शब्दः आगच्छति। नेत्रस्य अग्रे सः शब्दः गच्छतु। सीता बहन, आपका माइक बहुत हिल रहा है, उसको स्थिर रखिए जी। और पीछे से पंखा या किसी की आवाज आती, थोड़ा सा ध्यान कीजिए। अस्माकं माइक अस्ति, अस्माकं नियन्त्रणे भवतु, केवलं वदनार्थम् अथवा सम्भाषणार्थम् उपयुक्तं भवतु। अस्तु।
विश्वस्य प्रायः सर्वासु भाषासु पुस्तकानि लिखितानि सन्ति। अत्रापि बहूनि पदानि सन्ति। विश्वस्य का विभक्तिः, सर्वासु का विभक्तिः, भाषासु का विभक्तिः, पुस्तकानि लिखितानि का विभक्तिः इति अन्वेषयन्तु, स्वयं उत्तरं कुर्वन्तु। विश्वस्य षष्ठी विभक्ति, सर्व सप्तमी विभक्ति, बहुवचनम, बहुवचन और पुस्तकानि भाषासु पण प्रथमा बहुवचनम। समीचीनम्। उत्तरं दातुम् आवश्यकता नास्ति, स्वयम् उत्तरं चिन्तयन्तु। प्रायः इति पदमस्ति, एतस्य विषये जानन्ति का विभक्तिः? प्रायः किं पदं, कीदृशं पदं? प्रायः तो अव्यय है ना महोदय? आम्, प्रायः इति अव्ययं, लगभग इति अर्थः। विश्वस्य प्रायः सर्वासु भाषासु पुस्तकानि लिखितानि सन्ति। एतस्य वाक्यस्य मातृभाषायाम् अर्थम् अवगतवन्तः? विश्वस्य प्रायः सर्वासु भाषासु पुस्तकानि लिखितानि सन्ति। एतस्य अर्थं जानन्ति खलु सर्वे? आम्। अनुवादस्य आवश्यकता तो नास्ति। न विश्व में सर्व भाषा में पुस्तक लिखे हुए होते हैं। विश्व में, विश्वस्य का विभक्तिः, कः अर्थः? विश्व षष्ठी विभक्ति, एक वचन। तर्हि अर्थः कः भवति? षष्ठी विभक्त्याः अर्थः विश्व की। विश्व में नहीं, विश्व में नहीं, विश्व की। सर्वासु भाषासु का विभक्तिः? सप्तमी बहुवचनम। तर्हि कः अर्थः? सभी भाषाओं में। हाँ, सभी भाषाओं में पुस्तकानि लिखितानि सन्ति। एवं अर्थमपि चिन्तयन्तु, मातृभाषाया अपि बोधः आवश्यकः। अस्तु, अग्रे। बह्वीभिः भाषाभिः निबद्धानि पुस्तकानि, बहूनां देशानां पुस्तकानि एकत्र द्रष्टुं क्रेतुं च प्रतिवर्षं नवदेहल्यां विश्व पुस्तक प्रदर्शनी आयोजिता भवति। बह्वीभिः का विभक्तिः? मूल शब्दः कः? बहु, बहवः, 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 बहवी, हाँ, बह्वी शब्दः। लेखनी, लेखन्या, लेखनीभ्यां, लेखनीभिः। बह्व्या, बह्वीभ्यां, बह्वीभिः। बह्वीभिः भाषाभिः का विभक्तिः? तृतीया बहुवचनं। बह्वीभिः भाषाभिः निबद्धानि। निबद्धानि इत्युक्ते किं जानन्ति वा महोदय? यही तो हम पूछने वाले थे आपसे, आपने हमें उल्टा पूछ लिया। एवं वा? निबद्धानि इत्युक्ते उपरि वाक्य आगतमस्ति, पश्यतु। विश्वस्य प्रायः सर्वासु भाषासु पुस्तकानि निबद्धानि सन्ति। निबद्धानि अर्थात लिखितानि। लिखितानि। निबद्धानि अर्थात लिखितानि। हाँ, निबद्ध मतलब बांधी गई है, गूंथी गई है। तो पुस्तकों को कैसे गूंथते हैं? अक्षरों में। गूंथने का मतलब लिखना। चोटी को गूंथना हो तो कैसे गूंथते हैं आप? एक बाल को दूसरे बाल से जोड़ के, ऐसा ही करते हैं ना? हाँ, लेकिन यहाँ पर पुस्तक के कोई बाल होते हैं क्या? ऐसे गूंथ सकते हैं पुस्तक को? तो पुस्तकस्य ग्रंथनं कथं भवति? शब्दैः, अक्षरैः ग्रथितानि, निबद्धानि अर्थात लिखितानि।
विश्वस्य प्रायः सर्वासु भाषासु पुस्तकानि निबद्धानि सन्ति, लिखितानि सन्ति। बहुभिः भाषाभिः लिखितानि बहूनां देशानां पुस्तकानि। यदि वयम् एकत्र द्रष्टुम् इच्छामः, एकस्मिन् स्थाने द्रष्टुम् इच्छामः, तर्हि तत् सम्भवम् अस्ति वा? आम् अथवा न? अस्ति वा? आम् हाँ। तर्हि तानि पुस्तकानि कुत्र द्रष्टुं शक्नुमः? विश्वपुस्तकप्रदर्शनी विश्वपुस्तक प्रदर्शनी कुत्र द्रष्टुं शक्नुमः? विश्व पुस्तक प्रदर्शनी द्रष्टुमः। कां द्रष्टुं शक्नुमः इति प्रश्नः नास्ति मम। कुत्र द्रष्टुं शक्नुमः? नवदिल्ल्यां नवदेहल्यां द्रष्टुं शक्नुमः। विश्वपुस्तकप्रदर्शिन्यां द्रष्टुं शक्नुमः। कुत्र द्रष्टुं शक्नुमः? विश्वपुस्तकप्रदर्शन्याम् विश्व पुस्तक प्रदर्शनी में। पुस्तक विश्व प्रदर्शनी को देख सकते हैं या पुस्तक प्रदर्शनी में देख सकते हैं? प्रदर्शनी में तर्हि सप्तमी विभक्ति। विश्वस्य प्रायः सर्वासु भाषासु लिखितानि पुस्तकानि वयं विश्वपुस्तकप्रदर्शिन्यां द्रष्टुं शक्नुमः। तानि पुस्तकानि एकत्र द्रष्टुं शक्नुमः। एतदर्थं कस्याः आयोजनं भवति? विश्वपुस्तकप्रदर्शन्याः पुस्तकम् आयोजन विश्वपुस्तकप्रदर्शिन्याः आयोजनं भवति। कस्याः आयोजनं भवति? विश्वपुस्तकप्रदर्शिन्याः आयोजनं भवति। विश्वपुस्तकप्रदर्शिनी आयोजिता भवति। एतस्य यदि पर्यायरूपेण वाक्यं वदामः तर्हि विश्वपुस्तकप्रदर्शिन्याः आयोजनं भवति। वाक्यद्वयं विश्वपुस्तकप्रदर्शिनी आयोजिता भवति एतदपि वक्तुं शक्नुमः। और द्वितीयः प्रकारः अस्ति सरलः। विश्वपुस्तकप्रदर्शिन्याः आयोजनं भवति। अग्रे अस्ति विश्वपुस्तकप्रदर्शिन्याः आयोजनं नवदेहल्यां भवति, किन्तु विश्वपुस्तकप्रदर्शिन्याः आयोजनं कदा भवति? गतमासे भवति। विश्वपुस्तकप्रदर्शनी कदा भवति? प्रतिवर्ष विश्वपुस्तकप्रदर्शिन्याः आयोजनं प्रतिवर्षं भवति। कदा भवति? प्रतिवर्षं भवति। प्रतिवर्षं विश्वपुस्तकप्रदर्शिन्याः आयोजनं कुत्र भवति? विश्वपुस्तकप्रदर्शिन्याः प्रतिवर्षं आयोजनं भवति। प्रतिवर्षं नवदेहल्यां विश्वपुस्तकप्रदर्शिन्याः आयोजनं भवति, किन्तु प्रतिवर्षं नवदेहल्यां विश्वपुस्तकप्रदर्शिन्याः आयोजनं किमर्थं भवति? किमर्थं? किं प्रयोजनम्? निबद्धानि बहुना देशानां पुस्तकानि एकत्र प्रतिवर्षं नवदिल्ल्यां विश्वपुस्तकप्रदर्शिनीम् आयोजिता भवति। वाह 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 वाह, बहु उत्तमम्। चिन्तनार्थं किञ्चित् समयं स्वीकृतवन्तः, किन्तु सम्यक् उत्तरमस्ति। बहुभिः भाषाभिः लिखितानि पुस्तकानि एकत्र द्रष्टुं क्रेतुं च। बहूनां देशानां पुस्तकानि एकत्र द्रष्टुं क्रेतुं च।
किमर्थं बहु दीर्घं कारणमस्ति। एतानि पुस्तकानि एकत्र द्रष्टुमपि एकत्र क्रेतुमपि विश्वपुस्तकप्रदर्शिन्याः आयोजनं प्रतिवर्षं नवदेहल्यां भवति। सुन्दरम्। पुस्तकस्य एतस्य पाठस्य लेखकः अस्ति, सः वदति स्वस्य यात्रावृत्तान्तविषये। किं वदति? लेखकः वदति अहं गतमासे नवदिल्लीं गतवान्। लेखकः गतमासे नवदिल्लीं गतवान्। लेखकः कदा नवदिल्लीं गतवान्? गतमासे नवदिल्लीं गतवान्। कः गतमासे नवदिल्लीं गतवान्? सुन्दरं। पाठस्य लेखकः, पुस्तकस्य लेखकः न, पाठस्य लेखकः। कस्य लेखकः गतमासे नवदिल्लीं गतवान्? पाठस्य नवदिल्लीं गतवान्। सुन्दर। पाठस्य लेखकः गतमासे कुत्र गतवान्? पाठस्य लेखकः गतमासे नवदिल्लीं गतवान्। हाँ, नवदिल्ली शब्द से पर्यायवाची शब्द अस्ति नवदेहली। नवदिल्ली, नवदेहली। संस्कृत शब्द है देहली। देहली इत्युक्ते द्वारम्। इंडिया गेट, गेट अस्ति तद् द्वारम्। द्वारस्य कृते देहली शब्द अस्ति। घर का जो दरवाजा होता है, चौखट जो होती है, उसको क्या बोलते हैं? देहली। हिंदी में भी दहलीज बोलते हैं, ऐसा ही कुछ बोलते हैं। उर्दू शब्द है दहलीज। तो देहली शब्द, देहली शब्द मतलब जो दरवाजे की चौखट है, और उसी चौखट के आधार पे इंडिया गेट भी है वहां। तो देहली का दिल्ली हो गया है। देहली शब्द संस्कृतस्य, दिल्ली शब्द सामान्यः। अस्तु। सः लेखकः इतोपि वदति। किं किं वदति? अहं नवदेहलीं गतवान्, किन्तु एकाकी न गतवान्। अहम् एकाकी न गतवान्। मया सह मम माता, मम शिक्षिका च। मया सह मम शिक्षिका, माता च तत्र गतवत्यौ। लेखकेन सह नवदिल्लीं के गतवत्यौ? कस्य माता? मम माता। लेखकः स्वस्य विषये वदति, अतः मम माता। किन्तु वयं लेखकस्य विषये वदामः तर्हि लेखकस्य माता, शिक्षिका च तत्र गतवत्यौ। सुन्दरं, बहु उत्तमं। वयं तत्र विश्वपुस्तकप्रदर्शिनीं द्रष्टुं गतवन्तः। लेखकः, तस्य माता, शिक्षिकाः, ते सर्वे किमर्थं तत्र गतवन्तः? विश्वपुस्तकप्रदर्शिनीं द्रष्टुं गतवन्तः। सुन्दरं। ते सर्वे विश्वपुस्तकप्रदर्शनीं द्रष्टुं कुत्र गतवन्तः? नवदेहली। ते सर्वे विश्वपुस्तकप्रदर्शनीं द्रष्टुं नवदेहलीं गतवन्तः। सुन्दरं। पश्यन्तु, अत्र लेखकः स्वस्य विषये वदति। आत्मकथा अस्ति, किन्तु भवन्तः आत्मकथां न वदन्ति, भवन्तः लेखकस्य कथां वदन्ति। अतः अत्र पुरुष परिवर्तनं भवति। सः उत्तमपुरुषे वदति, वयं सर्वे प्रथमपुरुषे वदामः वाक्यानि। एतत् परिवर्तनं यदि जानीमः, अवगच्छामः, तर्हि भाषायाः बोधः सम्यक् अस्ति। अस्तु। अहं तां महानगरीं प्रथमवारं गतवान् आसम्। कः तां नगरीं प्रथमवारं गतवान् आसीत्? लेखकः तां नगरीं प्रथमवारं गतवान् आसम्। गतवान् आसम्। आसीत्। लेखकः तां महानगरीं प्रथमवारं गतवान् आसीत्।
लेखकः कां प्रथमवारं गतवान् आसीत्? लेखकः दिल्ली महानगरीं प्रथमवारं गतवान् आसीत्। प्रथमवारं गतवान् आसीत्। सुन्दर। न केवलं भारतात्, तत्र देहलीं गतवान्, तत्र सः लेखकः किं किं पश्यति, सः वदति न केवलं भारतात् अपितु विश्वस्य नैकेभ्यः देशेभ्यः। नैकः, नैक शब्द इत्युक्ते अनेकः, पर्यायवाची शब्दः। नैकेभ्यः अनेकेभ्यः, अनेकेभ्यः देशेभ्यः जनाः इमां पुस्तकप्रदर्शनीं द्रष्टुम् आगतवन्तः। इमाम्, इयम्, इमे, इमाः, इमाम्, इमे, इमाः। इदं शब्दस्य द्वितीया विभक्ति एकवचनम्। इमाम् पर्यायवाची अस्ति एताम्, एषा, एते, एताः, इयम्, इमे, इमाः। एताम्, एते, एताः, इमाम्, इमे, इमाः। इमाम् अर्थात एताम्। न केवलं भारतात् तत्र जनाः आगच्छन्ति, तत्र केवलं भारतात्, भारतदेशात् एव जनाः न आगतवन्तः, किन्तु विश्वस्य अनेकेभ्यः देशेभ्यः जनाः तां महानगरीं द्रष्टुं, तत्र विश्वपुस्तकप्रदर्शनीं द्रष्टुं जनाः आगतवन्तः। न केवलं भारतात् अपितु कुतः? विश्वस्य विश्वस्य केभ्यः देशेभ्यः? विश्वस्य नैके विश्वस्य नैकेभ्यः देशेभ्यः जनाः। हाँ, कतिभ्यः देशेभ्यः? नैकेभ्यः देशेभ्यः, अनेकेभ्यः देशेभ्यः जनाः किमर्थं तत्र आगतवन्तः? पुस्तक प्रदर्शनी द्रष्टुम् आगतवन्तः। सन्दर्भ, पुस्तक प्रदर्शनीं द्रष्टुम् आगतवन्तः। ते जनाः, देशेभ्यः आगताः जनाः, विदेशेभ्यः आगताः जनाः, ते पुस्तकविक्रेतॄन् परितः समवेताः सन्तः भारतीयभाषाभिः वैदेशिकभाषाभिः च, भाषाभिश्च वैदेशिकभाषाभिः च रचितानि पुस्तकानि क्रीणन्ति स्म। समवेताः इत्युक्ते, समवेताः इत्युक्ते जमा होकर, हाँ, एकत्रितः। समवेतायुयुत्सवः मामका पाण्डवश्चैव किमकुर्वत सञ्जय। समवेताः धर्मक्षेत्रे कुरुक्षेत्रे समवेता युयुत्सव। समवेताः अर्थात् एकत्रिताः, युयुत्सवः युद्ध इच्छुकाः, मामकः मम पुत्राः, पाण्डवाः पाण्डुराजस्य पुत्राः, किम् अकुर्वन्, किम् अकुर्वत् इति आत्मनेपदे अस्ति, परस्मैपदे भवति किम् अकुर्वन् सञ्जय। हे सञ्जय, युद्धस्य इच्छां मनसि स्वीकृत्य मम पुत्राः तथा पाण्डुपुत्राः धर्मक्षेत्रे कुरुक्षेत्रे एकत्रिताः अभवन्, किन्तु एकत्रिताः भूत्वा अग्रे ते किं किम् अकुर्वन् इति मां वदतु। समवेताः एकत्रिताः, तर्हि अत्रापि समवेताः शब्दः अस्ति, एकत्रिताः, किन्तु कुत्र समवेताः? पुस्तकविक्रेतॄन् परितः। परितः इति शब्दं श्रुतवन्तः वा सर्वे? परितः, चारों। हाँ, तर्हि पुस्तकविक्रेतॄणां परितः न, का विभक्तिः भवति अत्र? द्वितीया विभक्ति। अतः अस्ति ते पुस्तकविक्रेतॄन् परितः समवेताः सन्तः। सन्तः इति होते हुए, सन्, सन्तौ, सन्तः। अस् क्रियापदम अस्ति, अस्ति स्तः सन्ति। अस् का बनता है सन, संतौ संतः, शत्रु प्रत्यय। होते हुए, इकट्ठे होते हुए भारतीय भाषाभिः रचितानि पुस्तकानि क्रीणन्ति स्म, अपि च वैदेशिक भाषाभिः रचितानि अपि पुस्तकानि
क्रीणन्ति स्म। अर्थः स्पष्टः सर्वेषाम् एतस्य वाक्यस्य अथवा विस्तरः आवश्यकः? न स्पष्टः अस्ति। अन्येषां का स्थितिः? आम् महोदय। स्पष्टं कस्यापि स्पष्टः नास्ति तादृशः कोऽपि? अस्तु, अहं प्रश्नरूपेण पृच्छामि। ते कान् परितः समवेताः सन्तः भारतीयभाषाभिः वैदेशिकभाषाभिः च रचितानि पुस्तकानि क्रीणन्ति स्म? ते ते पुस्तकविक्रेतॄन् पुस्तकविक्रेतॄन् परितः समवेताः सन्तः भारतीयभाषाभिः वैदेशिकभाषाभिश्च रचितानि पुस्तकानि क्रीणन्ति स्म। ते पुस्तकविक्रेतॄन् परितः समवेताः सन्तः कानि पुस्तकानि क्रीणन्ति स्म? ते पुस्तकविक्रेतॄन् परितः समवेताः सन्तः भारतीयभाषाभिः वैदेशिकभाषाभिश्च रचितानि पुस्तकानि क्रीणन्ति स्म। सुन्दरं, बहु उत्तमम्। ते पुस्तकविक्रेतॄन् परितः समवेताः सन्तः भारतीयभाषाभिः वैदेशिकभाषाभिः च रचितानि पुस्तकानि किं कुर्वन्ति स्म? क्रीणन्ति स्म। ते पुस्तकविक्रेतॄन् परितः समवेताः सन्तः भारतीयभाषाभिः वैदेशिकभाषाभिश्च रचितानि पुस्तकानि क्रीणन्ति स्म। स्म इत्युक्ते किं? क्रीणन्ति स्म। स्म यदि नास्ति तर्हि कः अर्थभेदः? स्म अस्ति तर्हि कः अर्थभेदः? मह नास्ति तदा लट् लकारः वर्तमान तदा वाक्यं भूतकाले भविष्यति, भूतकाले भवति। स्म शब्दः अस्ति, स्म इति अव्ययम् अस्ति। स्म इति अव्ययम् अस्ति तर्हि लट् लकारस्य अर्थः अपि भूतकाले भवति। स्म यदि अव्ययं नास्ति तर्हि वर्तमानकाले एव अर्थः भवति। समीचीनं। तत्र द्वौ अत्र पुस्तकानि सन्ति। बहवः पुस्तकविक्रेतारः सन्ति। बहुभ्यः देशेभ्यः आगतानि बहुविभिः भाषाभिः लिखितानि पुस्तकानि सन्ति, रचितानि पुस्तकानि सन्ति। अत्र द्वौ संस्कृतपुस्तकविक्रेतारौ अपि आस्ताम्। तत्र कौ आस्ताम्? तत्र द्वौ संस्कृतपुस्तकविक्रेतारौ आस्ताम्। सुन्दर। द्वौ संस्कृतपुस्तकविक्रेतारौ आस्ताम्। तौ निकषा। निकषा इत्युक्ते किम्? आसपास में। पश्यन्तु, समया तथा निकषा। निकषा, समया तथा निकषा इति शब्दद्वयम् अस्ति। समया एतस्य अर्थः अस्ति समीपे अथवा निकटे। निकषा एतस्य अपि अर्थः अस्ति समीपे अथवा निकटे। किन्तु समीपे शब्दस्य प्रयोगः भवति, निकटे शब्दस्य समीपः प्रयोगः भवति, पार्श्वे इति शब्दस्य प्रयोगः भवति। तर्हि सामान्यरूपेण षष्ठी विभक्तिः भवति। किन्तु तस्य एव पर्यायवाची शब्दः समया इति प्रयोगः भवति, निकषा इति प्रयोगः भवति। तर्हि का विभक्तिः भवति? द्वितीया विभक्ति। हाँ, अधुना अहं परीक्षणं करिष्यामि, परिवर्तनं ददामि, अतः ध्यानपूर्वकं शृण्वन्तु। तौ निकषा। तौ इति का विभक्तिः, किं वचनं? प्रथमा द्विवचनं। शाबाश। गई भैंस द्वितीया विभक्ति। द्वितीया विभक्ति। अधुना तो उक्तवान् तौ निकषा। का विभक्तिः? द्वितीया द्विवचनं। हाँ, प्रथमापि अस्ति तौ, किन्तु अत्र निकषा शब्दं पश्यन्तु। हाँ, निकषा योगे द्वितीया द्विवचनं। तर्हि तौ निकषा किमर्थं लिखितं? तान् निकषा किमर्थं न लिखितं? विक्रेतारौ। द्वौ संस्कृत पुस्तक विक्रेतारौ।
हाँ, द्वौ विक्रेतारौ आस्तां तौ निकषा। अनेके पुस्तक विक्रेतारः आसन् तर्हि तान् न, निकषा। तान्, स्पष्टं? आम्, तौ निकषा अपि बहवः जनाः आसन्। अस्तु, अधुना यदि निकषा शब्दस्य प्रयोगं न करोमि, समीपे इति शब्दस्य प्रयोगं करोमि, तर्हि वाक्यं कथं भविष्यति? तयोः समीपे। समीपे कथं भविष्यति? षष्ठी द्विवचन तयोः समीपे। सुन्दरं। निकषा स्थाने समया इति शब्दस्य प्रयोगं करोमि, तर्हि कथं वाक्यं भविष्यति? तौ समया। कथं भविष्यति? अन्ये सर्वे वदन्तु। तौ समय हाँ, समया तथा निकषा शब्द अस्ति, तर्हि तौ समया तौ निकषा द्वितीया विभक्ति। किन्तु समीपे, निकटे अथवा पार्श्वे इति शब्दः अस्ति, तर्हि का विभक्तिः भवति? विभक्ति षष्ठी। एषः भेदः अस्ति। अर्थः समानः किन्तु विभक्ति एतयोः कृते भिन्ना अस्ति। तौ समया तौ निकषा, तयोः समीपे, तयोः निकटे, तयोः पार्श्वे। स्पष्टम्? अन्यत् वाक्यं समानम्। कौ निकषा बहवः जनाः आसन्। तौ निकषा बहवः जनाः आसन्। द्वौ संस्कृत पुस्तक विक्रेतारौ पुस्तकविक्रेतारौ निकषा बहवः जनाः आस्तां सुन्दरं। द्वौ संस्कृत पुस्तक विक्रेतारौ निकषा अपि बहवः जनाः आसन्। एतत् पूर्णम् उत्तरमस्ति। तौ निकषा इति संक्षिप्तम् उत्तरम्। उभयमपि उत्तरं समानमस्ति, किन्तु परीक्षायां प्रश्नः भवति तर्हि तौ निकषा इति न लिखन्तु, तत्र विस्तृतं लेखनीयं। द्वौ संस्कृत पुस्तक विक्रेतारौ निकषा। अत्र पाठे तु वयं पूर्ववाक्यं जानीमः, किन्तु तत्र परीक्षायां तु प्रश्नः स्वतन्त्रः भवति, अतः तत्र यथा प्रश्नः तथा उत्तरम्। अहम् अपि तत्र गन्तुं शिक्षिकाम् उक्तवान्। अहमपि तत्र गन्तुं मातरं च उक्तवान्। अहम् अपि तत्र गन्तुं शिक्षिकां मातरं च उक्तवान्। तत्र गन्तुं, कुत्र गन्तुं? पुस्तक विक्रेतारौ पुस्तक निकषा। हाँ, पूर्णं वाक्यं सम्यक् अस्ति प्रयत्नः। रमेश महोदय। संस्कृत पुस्तक विक्रेतारौ निकषा गन्तुं लेखकः तत्र गन्तुं शिक्षिकां मातरं च उक्तवान्। पुनः तत्र इति आवश्यकता नास्ति, स्थानम् उक्तवती भवती। संस्कृत पुस्तक विक्रेतारौ निकषा गन्तुं मातरं शिक्षिकां च उक्तवान्। समीचीनम्। अवगमनं भवति खलु? कठिनता तु नास्ति। लेखकः इतोपि वदति, किं वदति? मम शिक्षयित्री। शिक्षयित्री इत्युक्ते पर्यायवाची शब्द अस्ति वा पाठे? शिक्षयित्री एतस्य शिक्षिका, नेत्री, नेत्री एतस्य पर्यायवाची शब्दः शिक्षक, शिक्षिका। शिक्षयित्री एतस्य पर्यायवाची शब्दः शिक्षिका। नेत्री एतस्य पर्यायवाची शब्दः नेता, नेता। नेत्री। नायिका, कः? नायिका। और नेता एतस्य पर्यायवाची शब्दः नायक। नायक। नेता नायकः, नेत्री नायिका, शिक्षकः शिक्षयित्री, शिक्षकः शिक्षयिता,
शिक्षकः शिक्षयिता शिक्षयिता और शिक्षयित्री शिक्षिका। अवगतम? शिक्षयित्री शिक्षिका और शिक्षयिता शिक्षयिता शिक्षयितारौ शिक्षयितारः। स्पष्टम? शिक्षयित्री शिक्षयित्र्यौ शिक्षयित्र्यः। अहं मम शिक्षयित्रीं मातरं च तत्र गन्तुम् उक्तवान्। मम शिक्षयित्री एकाम् अष्टाध्यायीं क्रीतवती। लेखकस्य शिक्षिका कां क्रीतवती? लेखकस्य शिक्षयित्री एकाम् अष्टाध्यायी क्रीतवती। अष्टाध्यायी क्रीतवती। एकाम् अष्टाध्यायीं क्रीतवती। का विभक्तिः? द्वितीया। हाँ, स्मरन्ति खलु? द्वितीया एकवचनम्। एकाम् तत्र स्थापितयोः अन्ययोः द्वयोः पुस्तकयोः बृहतीम् आकृतिं दृष्ट्वा बृहतीम् आकृतिं दृष्ट्वा तद्विषये पुस्तकविक्रेतारम् अहम् अपृच्छम्। अपृच्छम् इति किं क्रियापदं? कः लकारः? किं वचनं? भूतकाल। लकारस्य नाम? लकार। उत्तम पुरुष एक वचन। उत्तम पुरुष एक। अहम् अपृच्छम्। अहम् अपृच्छम्। लेखकः अपृच्छत्। लेखकः अपृच्छन्। और लेखकाः लेखकः अपृच्छत् लेखकाः अपृच्छन्। और त्वम् अपृच्छ। अस्तु, स्मरणमस्ति सर्वेषाम्। उत्तमं पठन्ति, सम्यक् पठन्ति। अस्तु, अधुना इतोपि एकं परीक्षणं करोमि। तत्र स्थापितयोः अन्ययोः द्वयोः पुस्तकयोः योः एतत् किमस्ति? का विभक्तिः? किं वचनं? षष्ठी विभक्ति द्विवचन। हाँ, सुन्दरं। तत्र द्वे पुस्तके स्थापिते स्तः। तयोः द्वयोः पुस्तकयोः कां दृष्ट्वा? बृहतीम् आकृतिं दृष्ट्वा। कीदृशीम् आकृतिं दृष्ट्वा? पुस्तकयोः बृहतीम् आकृतिं दृष्ट्वा। बृहति शब्दस्य पर्यायवाची संस्कृतेन अस्ति वा? बृहति। महती। हाँ, महतीम् आकृतिं दृष्ट्वा। महत् शब्द यदि पुल्लिंगे अस्ति तर्हि महान् पर्वतः। नदी अस्ति तर्हि महान् नदी न, महती नदी। वयं हिंदी भाषायां वदामः हमारी संस्कृति बहुत महान है, हमारी संस्कृति महान है, किंतु संस्कृते एवं चलति वा? न। अस्माकं संस्कृतिः महती
अस्ति, महान् अस्ति न। अवगच्छन्ति खलु? आम्। अस्माकं संस्कृतिः महान् अस्ति न, अस्माकं संस्कृतिः महती अस्ति। तर्हि बृहतीम् आकृतिं दृष्ट्वा, महतीम् आकृतिं दृष्ट्वा तद्विषये लेखकः कम् अपृच्छत्? पुस्तकविक्रेतारं विक्रेतारम् तेन अपृच्छत्। आकृतिं दृष्ट्वा तद्विषये पुस्तकविक्रेतारम् अपृच्छम्। पुस्तक विक्रेतारम् हाँ। अपृच्छत्। हाँ, लेखकः पुस्तकविपणिं गतवान्, तत्र सः संस्कृतपुस्तकविक्रेतारौ दृष्टवान्। संस्कृतपुस्तकविक्रेतारौ दृष्ट्वा शिक्षिकां मातरं च स्वीकृत्य तत्र गच्छति। तत्र गत्वा सः सर्वाणि पुस्तकानि पश्यति, एतत् किं पुस्तकं, तत् किं पुस्तकं, तत् किं, तानि पुस्तकानि कानि इति सः सर्वं तद्विषये जानाति। पृष्ट्वा अनन्तरं सः किं करोति? तत्र द्वे पुस्तके स्थापिते पश्यति। ते द्वे पुस्तके बहु बृहती पुस्तके स्तः। एकं पुस्तकं बृहत् पुस्तकम् अस्ति, द्वे बृहती पुस्तके स्तः। बहूनि बृहन्ति पुस्तकानि सन्ति। बृहन्ति, बृहत्, बृहती, बृहन्ति नपुंसकलिङ्गे, किन्तु अत्र आकृति शब्द अस्ति, तर्हि बृहती शब्द भिन्नः, स्त्रीलिङ्गे अस्ति। द्वे बृहती पुस्तके पश्यति, सः एकं बृहत् पुस्तकं पश्यति, द्वे बृहती पुस्तके पश्यति, बहूनि बृहन्ति पुस्तकानि न पश्यति। किन्तु अत्र बृहती शब्द पुस्तकस्य विशेषणं नास्ति, अतः नपुंसकलिङ्गे नास्ति। अत्र बृहत् शब्दः स्त्रीलिङ्गे अस्ति, आकृति शब्दस्य विशेषणं। बृहती आकृतिः, बृहत्यौ आकृति, बृहत्यः आकृतयः प्रथमा विभक्तिः। बृहतीम् आकृतिं द्वितीया एकवचनं। बृहत्यौ आकृति द्विवचनं। बृहतीः आकृतिः द्वितीया एकवचनं। बृहतीम् आकृतिं पश्यति, तत्र द्वे बृहती पुस्तके स्तः। तयोः पुस्तकयोः बृहतीम् आकृतिं पश्यति, दृष्ट्वा तद् पुस्तकद्वयं किं किम् अस्ति, अथवा ते द्वे के पुस्तके स्तः, तयोः लेखकः कः अस्ति, प्रकाशकः कः अस्ति, तयोः पुस्तकयोः विषयः कः अस्ति, तत्र किम् अस्ति इति सर्वं सः पृच्छति। तयोः पुस्तकयोः नाम अपि ज्ञातुं सः इष्टवान्, इच्छां कृतवान्। इष्टवान् कः प्रत्ययः अस्ति? तवतु प्रत्यय। तवतु प्रत्ययः, समीचीनं। तवतु प्रत्ययः तु अस्ति, किन्तु धातुः कः अस्ति? इष्टवान्। कः धातुः? इष्ट धातु। इष्ट धातु। इष् अस्तु, इष् धातु अस्ति। तर्हि इष् धातोः वर्तमान काले रूपं कथं चलति, कथं प्रयोगः भवति? इच्छति। इच्छति। सम्यक्। इष् धातु अस्ति, तस्य प्रयोगः वर्तमान काले भवति इच्छति, इच्छतः, इच्छन्ति। इच्छां कृतवान्, नाम ज्ञातुम् इच्छां कृतवान्, इष्टवान्। स्पष्टं सर्वेषाम् अधुना? इच्छति, इच्छतः, इच्छन्ति। इच्छितवान् इति लट् तवतु प्रत्ययः नास्ति, और इषति, इषतः, इषन्ति इति रूपाणि न सन्ति। इच्छति। भवतां समीपे वाक्यव्यवहारपुस्तकं प्रथमादीक्षायाः पुस्तकानि सन्ति। तस्य परिशिष्टे भवन्तः द्रष्टुं शक्नुवन्ति। इकारेण पंचम चतुर्थं परिशिष्टमस्ति धातु क्रियापदानां परिशिष्टं। तत्र इष् इति धातु अस्ति, वर्तमान काले रूपम् अस्ति इच्छति। भविष्यकाले एषिष्यति इति रूपं भवति, स्मरन्ति वा? एषिष्यति। भूतकाले समीचीनम्। अतः इष् धातु अस्ति। अत्र पर्यन्तं स्पष्टम्। अग्रे सः आपणिकः, पुस्तकविक्रेता
एतस्य जिज्ञासाया समाधानं करोति। किं वदति? एते द्वे पुस्तके स्तः, द्वे बृहती पुस्तके स्तः, ते के स्तः? श्रीमद्भागवतम्। अत्र भागद्वये अस्ति, द्वयोः भागयोः निहितम् अस्ति। भागद्वये सप्तमी विभक्ति, दो भाग में किं पुस्तकम् अस्ति? श्रीमद्भागवतम् अस्ति इति कः कम् उक्तवान्? इति पुस्तक विक्रेता लेखकम् उक्तवान्। अत्र श्रीमद्भागवतं भागद्वये अस्ति इति लेखकः पुस्तकविक्रेतारम् उक्तवान्। सत्यं खलु? नहीं, पुस्तक विक्रेता लेखकम् अहं दोषं कृतवान्, अय्यो। सत्यं खलु? पुस्तकविक्रेता माम् उक्तवान्। माम् इत्युक्ते लेखकम् उक्तवान्। समीचीनम्। अहं श्रीमद्भागवतं क्रेतुं मातरं प्रेरितवान्। कः किं क्रेतुं कां प्रेरितवान्? लेखकः श्रीमद्भागवतं क्रेतुं मातरं प्रेरितवान्। वाह, क्या बात है, क्या बात है। का कम क्रीतवती? माता श्रीमद्भागवतं क्रीतवती। लेखकस्य माता तं क्रीतवती। सुंदर। लेखकस्य माता तं ग्रंथम् इत्युक्ते श्रीमद्भागवतं क्रीतवती। लेखकस्य शिक्षिका एकं पुस्तकं क्रीतवती। तस्य पुस्तकस्य नाम अस्ति गंगावतरण चंपुः। गंगा अवतरण चंपुः। चंपू इति एकं नाटककाव्यमस्ति। नाटकानि त्रिविधानि भवन्ति। एकं नाटकं भवति यत्र पद्यं भवति, श्लोकमयं, तस्य नाम अस्ति पद्यकाव्यं। किं नाम अस्ति? सर्वे अपि श्लोकाः भवन्ति, सर्वाणि अपि सुभाषितवत् सर्वे श्लोकाः भवन्ति। तत् काव्यं पद्यकाव्यं। कीदृशं काव्यं? एकं तादृशं काव्यं भवति यथा वयं पाठं पठामः। अत्र सर्वं गद्यम् अस्ति, अत्र पद्यं नास्ति, श्लोकः एकः अपि न भवति। तादृशं काव्यं किं भवति? गद्यकाव्यं। पद्यकाव्यं और गद्यकाव्यं। किन्तु एकं काव्यं तादृशम् अपि भवति यत्र पद्यमपि किञ्चित् अस्ति, किञ्चित् गद्यमस्ति, मिश्रितं काव्यं। तत् काव्यं चम्पू काव्यं। किं काव्यं भवति? चम्पू अर्थात् मिश्रणं। गद्यमपि अस्ति, पद्यमपि अस्ति, पुनः गद्यं पुनः पद्यं, मिश्रणं भवति। पूर्णं पद्यमपि नास्ति, पूर्णं गद्यमपि नास्ति, खिचड़ी। तादृशं गंगा अवतरण चंपू। द्वितीया विभक्ति। दीर्घ ऊकारांत शब्द अस्ति। इतोपि स्त्रीलिंगे दीर्घ उकारांत शब्द अस्ति वा? ऊकारांत स्त्रीलिंग शब्दं स्मरन्ति वा? चमूः। चमूः इत्युक्ते सेना। इतोपि दीर्घ उकार शब्दः? पंगु। इतोपि वधूः। इतोपि श्मश्रु। न, श्मश्रु इति नपुंसकशब्द उकारं। श्वश्रूः, वधूः, श्वश्रूः, चमूः, चम्पूः। एते शब्दाः ऊकारं स्त्रीलिंग शब्दाः। चम्पूं, चम्पौ, चम्पूः। तर्हि लेखकस्य शिक्षिका कां क्रीतवती? लेखकस्य शिक्षिका गंगावतरणं क्रीतवती। लेखकस्य शिक्षिका गंगावतरण चंपूं क्रीतवती। इतोपि किमपि क्रीतवती वा सा? पूर्वं किमपि क्रीतवती वा सा?
एकाम् अष्टाध्यायी कृतवती हाँ एतदपि स्मरन्तु कृतवती सा एकाम् अष्टाध्यायीं कृतवती अतः किमस्ति गङ्गावतरण चम्पूम् अपि कृतवती अपि शब्दः किमर्थमस्ति पूर्वं सा अष्टाध्यायीं कृतवती अनन्तरं गङ्गावतरण चम्पूम् अपि कृतवती संस्कृतपुस्तकापणस्य पार्श्वे हिंदी पुस्तकापणः आसीत् कस्य पार्श्वे किम् आसीत् संस्कृत पुस्तकापणस्य पार्श्वे हिंदी पुस्तकापणः आसीत् हाँ संस्कृत पुस्तकापणस्य समया हिंदी पुस्तकापणः आसीत् वाक्यं सम्यक् अस्ति वा किं भवति किं भविष्यति षष्ठी विभक्ति पुस्तकापणं समया हिंदी पुस्तकापणः आसीत् सुन्दरं किं भवति वाक्यं समया यदि प्रयोगः अस्ति संस्कृत पुस्तकापणं पार्श्वे समया हिंदी पुस्तकापणः आसीत् और निकषा प्रयोगं करोमि तर्हि भी वही आएगा संस्कृत पुस्तकापणं निकषा हिंदी पुस्तकापणः आसीत् सुन्दरं बहुत समीपे पार्श्वे और निकटे शब्द अस्ति तर्हि षष्ठी समया निकषा अस्ति तर्हि तृतीया एतस्यैव अभ्यासः आवश्यकः तस्य पार्श्वे च आङ्ग्लपुस्तकापणः आसीत् कस्य पार्श्वे आङ्ग्लपुस्तकापणः आसीत् हिंदी पुस्तकापणस्य पार्श्वे संस्कृत पुस्तकापणस्य पार्श्वे आङ्ग्लपुस्तकापणः आसीत् हाँ हिंदी पुस्तकापणस्य पार्श्वे आसीत् अथवा संस्कृत पुस्तकापणस्य पार्श्वे आसीत् कस्य पार्श्वे आसीत् संस्कृत पुस्तकापणस्य पार्श्वे एवं वा वाक्यं पुनः पठतु पूर्ववाक्यं प्रथमं पठन्तु नहीं हिंदी पुस्तकापणस्य कस्य पार्श्वे पुस्तकापणस्य पार्श्वे च आङ्ग्लपुस्तकापणः आसीत् सरलम् किन्तु व्यवस्थाबोधः आवश्यकः प्रथमं संस्कृतपुस्तकापणः अस्ति तस्य पार्श्वे हिंदी पुस्तकापणः अस्ति तस्य पार्श्वे इत्युक्ते हिंदी पुस्तकापणस्य पार्श्वे आङ्ग्लपुस्तकापणः अस्ति पार्श्वे शब्दस्थाने यदि समया निकषा करोमि तर्हि किं भविष्यति तस्य पार्श्वे तस्य समया सम्यक् अस्ति वाक्यं नहीं तयोः तस्य पार्श्वे नहीं तं पार्श्वे तस्य तस्य तं तं समया निकषा तं समया एतस्य अभ्यासः एव आवश्यकता अस्ति एतस्य नाम द्वितीया विभक्ति दक्षता तौ आपणौ परितः अधुना पश्यतु तौ आपणौ परितः महान् जनसम्मर्दः आसीत् जनसम्मर्दः इत्युक्ते किम् जनसमूहः आसीत् तौ पुस्तकापणौ परितः तौ इत्युक्ते किं कौ पुस्तकापणौ परितः हिंदी पुस्तकापण संस्कृत पुस्तकापणम् एवं वा तौ इत्युक्ते कौ हिंदी पुस्तकापण आंग्ल पुस्तकापण हाँ पश्यन्तु अत्र गड़बड़ भवति एतद् यदि सम्यक् न अवगच्छति संस्कृत पुस्तकापणस्य चर्चा समाप्ता अस्ति संस्कृत पुस्तकापणस्य समीपे हिंदी पुस्तकापणः अस्ति तस्य समीपे आंग्ल पुस्तकापणः तौ समया तौ निकषा तौ परितः तौ इत्युक्ते आंग्ल तथा हिंदी तौ इत्युक्ते अन्तिमद्वौ आंग्ल हाँ तथा हिंदी तौ परितः महान् जनसम्मर्दः आसीत् यथा संस्कृतस्य परितः जनाः संस्कृतपुस्तकापणं परितः जनाः आसन् तथैव हिंदी पुस्तकापणं परितः आङ्ग्लपुस्तकापणं परितः च महान् जनसम्मर्दः आसीत् तत्र यदा स हिंदी पुस्तकापणं दृष्टवती यदा आङ्ग्लपुस्तकापणम् अपि दृष्टवती जनसम्मर्दमपि दृष्टवती तदा
मम माता मम शिक्षिका माम् उपदिष्टवती। लेखकस्य शिक्षिका लेखकं किम् उपदिष्टवती? जनाः हिन्दीम् आङ्ग्लं च प्रकामं वदन्तु। प्रकामम् इत्युक्ते अवश्यं। प्रकामम् इत्युक्ते अवश्यं, निश्चयेन। निश्चय हाँ, जनाः हिन्दीं निश्चयेन वदन्तु। जनाः आङ्ग्लभाषाम् अवश्यं वदन्तु। तयोः पुस्तकानि, हिन्दी आङ्ग्लभाषयोः पुस्तकानि अपि अवश्यं पठन्तु। नास्ति दोषः, बाधा नास्ति, समस्या नास्ति, अवश्यं पठन्तु। किन्तु किम् अस्माकं मूलभाषां संस्कृतम्, अस्माकं मूलभाषां संस्कृतम्, अस्माकं भारतीयां संस्कृतिं च मा विस्मरन्तु। अतः आङ्ग्लभाषां पठन्ति, दोषः नास्ति। भवन्तः हिंदी भाषां पठन्ति, कष्टं नास्ति, अवश्यं पठन्तु, अवश्यं शृण्वन्तु। किन्तु किं वदन्ति? यत् अस्माकं मूलभाषा का अस्ति? संस्कृतम्। अस्माकं मातृभाषा का अस्ति? संस्कृतम् अस्ति। अस्माकं भारतीया संस्कृतिः अस्ति, तां संस्कृतिं मूलभाषां संस्कृतं च मा विस्मरन्तु, न विस्मरन्तु। अपि इतोपि सा किम् उक्तवती? संस्कृतं निन्दतः जनान् धिक्। कान् जनान् धिक्? संस्कृतं निन्दतः संस्कृतिं च निन्दतः जनान् धिक्। हाँ, तर्हि अत्र विभाजनं भवति वाक्यस्य। संस्कृतं निन्दतः जनान् धिक्, संस्कृतिं निन्दतः जनान् धिक्। वाक्यद्वयमस्ति। संस्कृतं निन्दतः जनान्, संस्कृत की निंदा करने वाले जनान् धिक्, धिक्कार। अत्र द्वितीया विभक्ति किमर्थम्? हाँ, धिक् शब्द अस्ति धिक्कार योगे। संस्कृतिं निन्दतः जनान् धिक्, संस्कृतं निन्दतः जनान् धिक्। इति सा कान् जनान् भर्त्सितवती? सा संस्कृतविरोधिनः जनान् भर्त्सितवती। भर्त्सनां कृतवती अर्थात निंदां कृतवती, डांट लगाई, डांट लगाई, फटकार लगाई। अस्तु, अत्र संस्कृत विरोधिनः का विभक्तिः? किं प्रातिपदिकं? द्वितीया बहुवचनं। विरोधिन् शब्द। तर्हि एतस्य प्रथमा द्वितीया विभक्तिं कोऽपि वक्तुं शक्नोति वा? सीताबेन अग्रवाल, सीता महोदया वदति वा? विरोधी शब्दस्य प्रथमा द्वितीया विभक्ति, विरोधिन् प्रातिपदिकम्। विरोधी, विरोधिनो, विरोधिनः। प्रथमा। अग्रे द्वितीया विभक्तिः? विरोधिनं, विरोधिनौ, विरोधिनः। विरोधी, संस्कृत विरोधी, संस्कृत विरोधिनौ, संस्कृत विरोधिनः प्रथमा। संस्कृत विरोधिनं, संस्कृत विरोधिनौ, संस्कृत विरोधिनः द्वितीया। संस्कृत विरोधिनः जनान् वर्जितवती अपि। ततः वयं, ततः इत्युक्ते संस्कृत पुस्तक समीपात्, संस्कृत पुस्तकापण समीपात् वयं पार्श्वे हिंदी पुस्तकापणः अस्ति, हिंदी पुस्तकापणं गतवन्तः। अहं कां कथाम् आधृत्य केन विरचितं किं क्रेतुम् ऐच्छम्? लेखकः रामायणीं कथाम् आधृत्य तुलसीदासेन विरचितं रामचरितमानसं क्रेतुम् ऐच्छम्। रामचरितमानसं क्रेतुम् इच्छामि।
अहम ऐच्छम ऐच्छन् अहम ऐच्छम लेखकः ऐच्छत् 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 हाँ अस्तु तर्हि ऐच्छत् ऐच्छत् एतस्य अभ्यासं कुर्मः लेखकः ऐच्छत् लेखकौ ऐच्छताम् ऐच्छतौ ऐच्छताम् ऐच्छताम् लेखकौ ऐच्छताम् लेखकाः ऐच्छन् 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 त्वम् त्वम् ऐच्छः ऐच्छः वाह सुन्दरं युवां युवाम् ऐच्छताम् ऐच्छतां यूयं यूयं इच्छत यूयम् ऐच्छत् इच्छत समीचीनं बहु उत्तम अभ्यासः सर्वेषाम् अहम् इच्छाम ऐच्छम् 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 आवाम् ऐच्छम् इच्छावः ऐच्छाव ऐच्छाव विसर्गः नास्ति ऐच्छाव मया इच्छाव ऐच्छाम ऐच्छाम सुन्दरं तर्हि लेखकः किम् इष्टवान् ऐच्छम् इत्युक्ते इष्टवान् उपरि आगतमस्ति ज्ञातुम् इष्टवान् ज्ञातुम् ऐष्टम् तर्हि लेखकः किम् इष्टवान् रामायणीं कथां रामायणी कथां कः लिखितवान् अस्ति जानन्ति भवन्तः तुलसीदास न रामायणीं कथां लिखितवान् अस्ति महर्षि वाल्मीकिः मूलपुस्तकं लिखितवान् रामायणं सर्वप्रथमं प्राचीनम् अस्ति वाल्मीकि रामायणं श्रीरामस्य समये एव वाल्मीकिः लिखितवान् लवकुशौ तां कथां श्रावितवन्तौ ततः अनन्तरं रामायणम् आधृत्य रामायणस्य आधारेण बहूनि पुस्तकानि लिखितानि कन्नडे अन्य भिन्नकथा अस्ति केरले भिन्नकथा अस्ति उत्तरभारते दक्षिणभारते पूर्वोत्तरभारते भिन्नभिन्नाः बह्व्यः कथाः सन्ति किन्तु उत्तरभारते एका प्रसिद्धा कथा अस्ति अथवा एकं प्रसिद्धं कथानकम् अस्ति तुलसीदासविरचितं रामचरितमानसं तत् हिंदी भाषा समानम् अस्ति अवध भाषया लिखितमस्ति तर्हि तत् पुस्तकं बहु प्रसिद्धम् अभवत् सा रामकथा बहु प्रसिद्धा अभवत् रामायणम् आधृत्य आधरति आधरतः आधरन्ति वर्तमान काले ल्यप् प्रत्यय भवति आधृत्य धरतः धरन्ति आ उपसर्ग आधृत्य आधारीकृत्य आश्रित्य पर्यायवाची तर्हि वाल्मीकि रामायणम् आधृत्य तुलसीदासेन विरचितं रामचरितमानसं क्रेतुं लेखकः ऐच्छत् परन्तु तत् पुस्तकं तत्र न आसीत् नासीत् तत् पुस्तकं कुत्र नासीत् रामचरितमानसं कुत्र न आसीत् रामचरितमानसं हिंदी पुस्तकापणं नासीत् हिंदी पुस्तकापणे नासीत् अतः वयं कौ कृत्वा आङ्ग्लपुस्तकापणं गतवन्तः प्रेमचन्द्रस्य द्वौ उपन्यासौ कृत्वा आङ्ग्लपुस्तकापणं तौ गतवन्तः प्रथमं संस्कृतपुस्तकापणौ गतवन्तः ततः अष्टाध्यायीं श्रीमद्भागवतं गङ्गावतरणं चम्पूम् इत्यादीं कृत्वा हिंदी पुस्तकापणं गतवन्तः तत्र रामचरितमानसं क्रेतुम् ऐच्छत् किन्तु तत् पुस्तकं न आसीत् अतः तस्य स्थाने प्रेमचन्दस्य द्वौ उपन्यासौ क्रीतवन्तः तौ उपन्यासौ क्रीत्वा ते लेखकः तस्य माता शिक्षिका च ते आङ्ग्लपुस्तकापणं हिंदी पुस्तकापणस्य समीपे आङ्ग्लपुस्तकापणं गतवन्तः
लेखकस्य माता कस्याः कृते कति पुस्तकानि क्रीतवती? लेखस्य भगिन्याः कृते त्रीणि आङ्ग्लपुस्तकानि क्रीतवती। कृतवती। सुन्दरम्। पुस्तकविपणी बहु दीर्घा भवति। पुस्तकविपणीम् उभयतः पुस्तकप्रदर्शनीम् उभयतः के आस्ताम्? तयः विपणी आस्ताम्। विपणी इति किं वचनं? विपणी किं वचनमस्ति? द्वितीया प्रथमा द्विवचनौ प्रथमा द्विवचनम्। एकवचने किं भवति? पणि ह्रस्वैकारान्तः दीर्घैकारान्तः? स्त्रीलिंग शब्द विपणिः विपणी विपण्यः। विपणयः। पुस्तक प्रदर्शनी निकषा विपणिः आसीत्। पुस्तक प्रदर्शनी उभयतः विपणी आस्ताम्। पुस्तक प्रदर्शनी परितः विपणयः आसन्। स्पष्टं? वयम् उभे अपि विपणी गत्वा, विपणी इत्युक्ते दुकान बाजार दुकान। पुस्तक प्रदर्शनी मध्ये तु पुस्तकानि सन्ति, किन्तु विपणी मध्ये भिन्न भिन्नानि वस्तूनि। ये जनाः पुस्तकानि द्रष्टुम् आगच्छन्ति ते अन्यानि वस्तूनि अपि क्रीणन्ति। गृहस्य वस्तूनि, भोजनस्य वस्तूनि, खाद्यवस्तूनि, अल्पाहारः, अन्यानि बहुविधानि वस्त्राणि, गृहशोभार्थं किं किम् आवश्यकं तत् सर्वाणि वस्तूनि अपि विपण्यां सन्ति। वयम् उभे अपि विपणी गत्वा, उभे इत्युक्ते द्वे अपि, वामतः दक्षिणतः अपि द्वे अपि विपणी गत्वा विविधवस्तूनि च क्रीत्वा कुत्र प्रत्यागतवन्तः? अतिथिगृहं प्रत्यागतवन्तः। सुन्दरम्। एकवारम् एतं पाठम् अधुना पुनः पठामः। भवत्सु कः वाचनं करोति? अहं करोमि आचार्य। सीताबेन अग्रवाल, सीता महोदय अन्ये सर्वे म्यूट् पठन्तु। अन्ये सर्वे अपि स्वस्थाने पठन्तु। सीताबेन पठति। स्वागतम्। विश्व पुस्तक प्रदर्शनी। विद्यां विना मनुष्यः पशुसदृशः भवति। विद्याभ्यासाय पुस्तकानां महती आवश्यकता वर्तते। विश्वस्य प्रायः सर्वासु भाषासु पुस्तकानि लिखितानि सन्ति। बह्वीभिः भाषाभिः निबद्धानि बहूनां देशानां पुस्तकानि एकत्र द्रष्टुं क्रेतुं च प्रतिवर्षं नवदेहल्यां विश्वपुस्तक प्रदर्शनी आयोजिता भवति। अहं गतमासे नवदिल्लीं गतवान्। मम शिक्षिका माता च तत्र गतवत्यौ। वयं तत्र विश्वपुस्तक प्रदर्शनीं द्रष्टुं गतवन्तः। अहं तां महानगरीं प्रथमवारं गतवान् आसम्। न केवलं भारतात् अपि तु विश्वस्य नैकेभ्यः देशेभ्यः जनाः इमां पुस्तक प्रदर्शनीं द्रष्टुम् आगतवन्तः। ते पुस्तक विक्रेतॄन् परितः समवेताः सन्तः भारतीय भाषाभिः वैदेशिक भाषाभिश्च रचितानि पुस्तकानि क्रीणन्ति स्म। सुन्दरं, पर्याप्तं पर्याप्तम्। अक्षय महोदय अग्रे पठतु। सुन्दरं, बहु उत्तमं। वाचनं सम्यक् अस्ति, स्पष्टमस्ति, उच्चारणमपि। अक्षय महोदय।
कुतः पठामि अहं? ते पुस्तकविक्रेतॄन् परितः एतत् वाक्यं समाप्तं। ततः अग्रे तत्र आम्। तत्र द्वौ संस्कृतपुस्तकविक्रेतारौ आस्ताम्। तौ निकषा अपि बहवः जनाः आसन्। अहम् अपि तत्र गन्तुं शिक्षिकां मातरं च उक्तवान्। मम शिक्षयित्री एकाम् अष्टाध्यायीं क्रीतवती। तत्र स्थापितयोः अन्ययोः द्वयोः पुस्तकयोः बृहतीम् आकृतिं दृष्ट्वा तद्विषये पुस्तकविक्रेतारम् अहम् अपृच्छम्। तयोः पुस्तकयोः नाम अपि ज्ञातुम् इष्टवान्। श्रीमद्भागवतम् अत्र भागद्वये अस्ति इति पुस्तकविक्रेता माम् उक्तवान्। अहं श्रीमद्भागवतं क्रेतुं मातरं प्रेरितवान्। माता तं ग्रन्थं क्रीतवती। मम शिक्षिका गङ्गावतरणचम्पूम् अपि क्रीतवती। सुन्दरं, बहु उत्तमम्। अग्रे सुषमा महोदय, सुषमा गोखले। आम् आचार्य। कहाँ से शुरू करना है आचार्य? मैं अंदर थी इसलिए सुनाई नहीं दी लास्ट लाइन। संस्कृतपुस्तकापणस्य पार्श्वे अन्तिमः परिच्छेदः। आम् आम् आम्। संस्कृतपुस्तकापणस्य पार्श्वे हिन्दीपुस्तकापणः आसीत्। तस्य पार्श्वे च आङ्ग्लपुस्तकापणः। तौ आपणौ परितः महान् जनसम्मर्दः आसीत्। तत्र मम शिक्षिका माम् उपदिष्टवती, जनाः हिन्दीम् आङ्ग्लं च प्रकामं वदन्तु, तयोः पुस्तकानि अपि पठन्तु, परन्तु अस्माकं मूलभाषां संस्कृतं भारतीयां संस्कृतिं न विस्मरन्तु। संस्कृतं संस्कृतिं च निन्दतः जनान् धिक् इति सा संस्कृतविरोधिनः जनान् भर्त्सितवती अपि। ततः वयं हिन्दीपुस्तकापणं गतवन्तः। अहं रामायणीं कथाम् आधृत्य तुलसीदासेन विरचितं रामचरितमानसं क्रेतुम् ऐच्छम्, परन्तु तत् पुस्तकं तत्र नासीत्। अतः प्रेमचन्दस्य द्वौ उपन्यासौ क्रीत्वा वयम् आङ्ग्लपुस्तकापणं गतवन्तः। मम माता भगिन्याः कृते 3 आङ्ग्लपुस्तकानि क्रीतम्। पुस्तकप्रदर्शनीम् उभयतः विपणिम् आस्ताम्। वयम् उभे अपि विपणिं गत्वा ततः विविधवस्तूनि च क्रीत्वा अतिथिगृहं प्रत्यागतवन्तः इति। सुन्दरं, बहु उत्तमं, शोभनं। पठनं सम्यक् अस्ति, अभ्यासः सम्यक् अस्ति। श्रीमद्भागवतम् इति नपुंसकलिङ्ग शब्दः, सत्यं। भर्त्सितवती इति कः धातु? भर्त्स धातु अस्ति। भर्त्स धातु अस्ति, तस्य प्रयोगः भवति भर्त्सयति, भर्त्सयतः, भर्त्सयन्ति। एवं भर्त्स क्रियापदमस्ति, किन्तु भर्त्सयति यथा पूजयति, कथयति, एवं एतस्य प्रयोगः भवति। भर्त्सना करना, डांटना, फटकार लगाना इति एतस्य अर्थः। आधृत्य, आधरति, सम्यक्। अस्तु, अग्रे प्रश्नोत्तराणि सन्ति पाठम् आधृत्य।
गतमासे बालकः अथवा लेखकः कुत्र गतवान्, शिक्षिका किं किं क्रीतवती, बालकः श्रीमद्भागवतं क्रेतुं कां प्रेरितवान्। द्वितीया विभक्त्याः प्रश्नाः सन्ति। कुत्र गतवान् द्वितीया विभक्ति, किं किं क्रीतवती द्वितीया, कौ परितः जनसम्मर्दः आसीत् द्वितीया, कान् धिक् शिक्षिका कान् धिक् इति उक्तवती द्वितीया विभक्ति। द्वितीया विभक्त्याः पाठः अस्ति, तर्हि सर्वे अपि प्रश्नाः द्वितीया विभक्तिम् आश्रित्य मुख्यरूपेण भवन्ति। अवगच्छन्ति खलु? तर्हि एतानि उत्तराणि स्वयं लेखितुं शक्नुवन्ति अथवा मम सहयोगः अपेक्षितः अस्ति? नहीं, आं महोदय, प्रयत्नं अपने आप लिखेंगे। परिश्रम करोमि। अस्तु, अग्रे पश्यन्तु। द्वितीयम्, उदाहरणानुसारं रिक्तस्थानं पूरयन्तु। छात्रः, विद्यालय एकवचनं, बहुवचनं, द्विवचनं। विद्यालय शब्द एकवचनं। छात्रः विद्यालय गच्छति, छात्रः विद्यालयं गच्छति। कार्यदर्शी इत्युक्ते निरीक्षकः। कार्यदर्शी अत्र प्रातिपदिकं किम् अस्ति? दर्शिन्। कार्यदर्शी, कार्यदर्शिनौ, कार्यदर्शिनः। कार्यं यः पश्यति, निरीक्षणं करोति, सः कार्यदर्शी। द्वितीया विभक्ति अत्र कार्यकर्तृशब्दस्य बहुवचनं। किं भविष्यति उत्तरं? कार्यकर्तॄन् सहायते। माता रिक्तस्थानं शिशुं दर्शयति। सुन्दरम्। एवं उत्तराणि कर्तुं शक्नुवन्ति? आं महोदय। कष्टं तु द्वादशं वाक्यं। राष्ट्रपतिः रिक्तस्थानम् अधितिष्ठति। अधितिष्ठति। अन्तिमं वाक्यं। रावणः महेश्वरं वरं याचते। सुन्दरम्। अग्रे अस्ति तृतीयः प्रश्नः। द्वितीया विभक्ति रूपाणि। दुहिता, दुहितरौ, दुहितरः। प्रथमा, किन्तु अत्र द्वितीया विभक्ति रूपाणि। विसर्गः अथवा नकारः? विसर्गः। विसर्गः स्त्रीलिंग शब्दः। अस्तु। मन्त्री, वधू, वक्ता एतेषां रूपाणि लेखितुं शक्नुवन्ति स्वयं? प्रथमाया नास्ति, प्रथमायाः मनसि वदतु, अत्र द्वितीयायाः लिखन्तु, अत्र प्रथमा विभक्तिं मा लिखन्तु। अग्रे अस्ति शिरसि। अन्तर्निर्देशं कुर्वन्तु। अन्तर्निर्देश इत्युक्ते प्रातिपदिकस्य अन्तर्निर्देशः। शिरसि कीदृशः शब्दः? सकारान्त और वचनं द्विवचनं, किन्तु लिंगं किम् अस्ति? स्त्रीलिंगम्। सम्यक् खलु? नपुंसकलिङ्गम् अस्ति। तर्हि एकवचने, द्विवचने, बहुवचने रूपं कथं भवति? शिरः, शिरसि, शिरः, शिरसि, शिरांसि। प्रथमा। द्वितीयायां किं भवति? समानं। शिरः, शिरांसि। मनः, मनसि, मनांसि। यशः, यशसि, यशांसि। पयः, पयसि, पयांसि। नपुंसकलिङ्गम् अस्ति, अतः द्विवचनं। स्त्रीलिङ्गम् अस्ति तर्हि ईकारान्त प्रथमा एकवचने भवति, तर्हि सकारान्तं न भवति, ईकारान्तं भवति। वयं जानीमः, किन्तु लेखनसमये अवधानं, जागरूकता आवश्यकी।
अभ्यास जागरूकता भवतु। कुक्षि कटिः कटिः शब्दः किमन्तः शब्दः किं लिङ्गः का विभक्ति किं वचनं कटि दीर्घ ईकारान्त स्त्रीलिंग शब्दः द्वितीया बहुवचनम्। सम्यक् अस्ति वा उत्तरं सम्यक् अस्ति पूर्णतया कोऽपि विकल्पः एकवचनम् एकवचनं कटिः बहुवचनं द्वितीया बहुवचनं दधीः बहुवचनं किमन्तः शब्दः दीर्घ इकारान्त दीर्घ इकारान्तः कटिः कटिः किमन्तः शब्दः मूर्तिः किमन्तः शब्दः स्वैकारान्त स्त्रीलिङ्ग शब्दः कटि शब्द ह्रस्व इकारान्त अस्ति दीर्घ इकारान्त नास्ति रूपं समानं ह्रस्व दीर्घ इकारे द्वितीया बहुवचने रूपं समानं किन्तु कटिः कटिवेदना मराठी भाषायां कटि शब्दं दीर्घ लिखन्ति ह्रस्व एव कटि मतलब कटि कमर ओ कटिवेदना कमर दर्द अच्छा उदाहरणं विशिष्टानि प्रथमान्तपदानि द्वितीयान्तपदानि विधाय वाक्यानि रचयत। अत्र प्रथमान्तपदानि सन्ति कर्ता कर्म क्रिया सः भूमिः खनति। अत्र प्रथमान्तपदस्य अस्ति द्वितीया परिवर्तनं कुर्वन्तु सः भूमिः खनति खनति मतलब खोदता है भूमिं खनति सः भूमिं खनति। अग्रे द्वितीयं वाक्यमस्ति सः दधि मथनाति दधिं मथनाति सः दधिं मथनाति। सम्यक् अस्ति खलु वाक्यं शुद्धं नपुंसकलिंग है दधि ही आएगा दधि दधिम् इति न भवति दधिनी दधीनि दधि दधिति दधीनि दधिं नास्ति दधि एतत् अवधानम् आवश्यकम्। अग्रे तृतीयं वाक्यं मधु लेढि लेढि इति नूतनं क्रियापदमस्ति लेहनं करोति लेढि अर्थात् चाटता है। एतस्य द्विवचनं बहुवचनं मा पृच्छन्तु लेढि लीडः लिहन्ति इति भवति लिहन्ति इति बहुवचने ते मधु लिहन्ति जैसे दोग्धी आया था क्रियापद उसी का ये छोटा सा भाई है लेढी। कुछ क्रियापद आपके विचित्र से हैं आपके लिए थोड़े नए होंगे इसलिए एक वचनम जानन्तु दोग्धी दुग्धः दुहन्ति लेढी लीडः लिहन्ति किन्तु स्मरणं न भवति चिन्ता मास्तु मधु लेढी। चतुर्थ महोदय लेढी द्विवचनं लीढः ली ह्रस्व इ लीढः लिहन्ति आवश्यकता नास्ति केवलं परिचयार्थम् उक्तवान् अहम् एतादृशमपि संस्कृते भवति। चतुर्थं वाक्यं सः सूक्तयः चिनोति सः सूक्तिं चिनोति सुन्दरं शुद्धं वाक्यं सूक्तिः सूक्तयः बहुवचने अस्ति खलु बहुवचनं यदि मैं आपको 1 रुपया देता हूं और बदलने के लिए कहता हूं तो आप 1 रुपये को परिवर्तन करेंगे लेकिन मैं आपको 100 का नोट देता हूं परिवर्तन करके आप मुझे कितना 1 रुपया लौटाएंगे 100 रुपया 1 का कूपन देंगे या 100 का 100 का देंगे ना कूपन। ऐसे यहाँ पर बहुवचनस्य शब्दस्य केवलं विभक्ति परिवर्तनम् आवश्यकं वचनं न परिवर्तयामः। सः ग्रन्थिः उद्घाटयति सः ग्रन्थिम् उद्घाटयति ग्रन्थिं शुद्धमस्ति वाक्यम् आम् अथवा न शुद्धमस्ति वाक्यम्
ग्रंथि ग्रंथिः क्या आएगा? यही देखिए, आएगा। कंफ्यूज हो गए ना? थी ग्रंथि ही शब्द एक वचन का है या बहुवचन का? बहुवचन है। बहुवचन बहुवचन है, बहुवचन है। ग्रंथि बहुवचन कहाँ था? ग्रंथि एक वचन है ना? ग्रंथि पुल्लिंग ग्रंथि एक वचन एक वचन। उद्घाटयति। हाँ, यही तो मैं आपको कंफ्यूज कर रहा हूँ और आप हो भी रहे बड़े अच्छे से। ग्रंथि ग्रंथम ग्रंथ पुल्लिंग अथवा स्त्रीलिंग? को बहुवचन में बदलना है, लेकिन एक वचन को एक वचन में। और ग्रंथि शब्द बहुवचन का है या एक वचन? एक वचन का है, एक वचन का है। वचन का है ग्रंथि माय। हाँ, ग्रंथि में आएगा। मैं कंफ्यूज कर रहा हूँ, आराम से हो गया। ठीक है, तो इसको सोच करके आराम से लिखिए, खुले माइंड से। अंतिमम शब्दम पश्यन्तु कशेरुः। कशेरुः इत्युक्ते मेरुदंडः। आपकी जो रीढ़ की बैकबोन है ना, जिसके बेस पर हम खड़े हैं, खड़े होते हैं, बैठते हैं, बैकबोन, करोड़रज्जु, उसको बोलते हैं कशेरुः। वाक्यम कुर्वन्तु। सः परीक्षते। कशेरुं परीक्षते। सः कशेरुं परीक्षते। एवं एतानि वाक्यानि लिखन्तु। अभ्यासं पूर्णं कुर्वन्तु। श्वः रविवासरः अस्ति, अवकाशः अस्ति, तर्हि अभ्यासं पूर्णं कृत्वा एतानि द्वितीया विभक्त्याः सुभाषितानि सन्ति। अत्र स्पष्टानि न सन्ति, भवतां पुस्तके स्पष्टानि सन्ति। ततः दृष्ट्वा एतानि सुभाषितानि अपि एकवारं पठन्तु। अग्रे वयं कथां पठिष्यामः सुभाषितानन्तरम्। अतः सुभाषितानि एकदा पठित्वा अभ्यासं कृत्वा आगच्छन्तु। श्वेता महोदय, भवती एतानि सुभाषितानि उच्चारणं कृत्वा वाट्सएप समूहे स्थापयति वा रेकॉर्डिंग कृत्वा? अस्ति वा श्वेता? आं महोदय, प्रयत्नं करोमि। एतानि अपि स्थापयतु। पूर्वपाठस्य अपि सुभाषितानि भवती अपि स्थापयतु। प्राप्तिः अस्ति वा? प्राप्तिः अस्तु, भवती अपि स्थापयतु, प्राप्तिः अपि स्थापयतु। यस्य यस्य लयः सम्यक् अस्ति सः स्थापयितुं शक्नोति वाट्सएप समूहे। तत्र अधः लिखतु, जब आप चैट बॉक्स में रखते हैं व्हाट्सएप में, तो नीचे लिख दीजिए इसमें कौन सा सुभाषित है। प्रारंभिक विना वेदम डॉट डॉट करके लिख दीजिए, अथवा विना वेदम अथवा पंच सुभाषितानि एकशः सन्ति तर्हि द्वितीया विभक्त्या सुभाषितेषु द्वितीया प्रयोगाः एतत् हेडिंग स्थापयतु। तेन ये पश्यन्ति तेषां सुविधा भवति। येषाम् उच्चारणं शुद्धम् अस्ति, स्पष्टं लयः सम्यक् अस्ति, ते स्थापयितुं शक्नुवन्ति। एतेन परस्परं स्वाध्यायः भवति। पुनः भवतां सर्वेषां सौकर्यार्थं सुविधार्थं अक्षय महोदयः वर्गं स्वीकरोति, अवलोकन वर्गं। जयश्री दवे महोदया अपि साहाय्यं करोति। एतेषां परिश्रमः अस्माकं कृते अस्ति, वयं लाभं स्वीकुर्मः। यदि समयः अनुकूलः अस्ति तर्हि अवलोकनवर्गे अवश्यम् आगच्छामः। यदि नास्ति तर्हि तद्विषये वयं सूचनां समूहे स्थापयामः। एते आगच्छन्ति, वयं न गच्छामः तर्हि एतेषां समयः अपि गच्छति। तर्हि इच्छा अस्ति, अनुकूलता अस्ति तर्हि वयम् अत्र सूचयामः यत् अहं वर्गम् आगमिष्यामि, अहम् आगन्तुम् इच्छामि। कंडूयते, खुजली करना। कंडूयते, खुजली करना, खुजलाना। अस्तु, तर्हि पाठं वयम् अत्रैव सम्पन्नं कुर्मः। एतानि सुभाषितानि श्वेता महोदया समूहे स्थापयति। अद्य एव सम्भवति चेत् अद्य एव स्थापयतु, नो चेत् प्रातः स्थापयतु। भवन्तः अस्माकम् उद्घाटन कार्यक्रमः अस्ति बालकेन्द्रस्य श्वः, अनन्तरम् अहं स्थापयामि। अस्तु, सायङ्काले प्रयत्नं करोमि। अस्तु। अन्यच्च कार्यक्रमस्य सफलतार्थं बालकेन्द्रस्य उद्घाटनार्थं हार्दिक शुभाशयाः। धन्यवादः महोदय। पाटिल महोदयस्य स्थाने अस्ति तदेव खलु? आमामां। श्रिया भगिनी। गतवर्षे वयम् आन्लैन् माध्यमेन कृतवन्तः। गतवर्षे आमां। समर्थः अपि पठितवान् अस्ति, समर्थमपि तत्र सः स्वीकरोतु, उपविशतु। न महोदय, सः आगन्तुं न इच्छति। किमर्थं? प्रशिक्षणार्थं सः न गतवान् आसीत्। चिन्ता मास्तु, तं तत्र उपवेष्टुं वदतु। अहमपि अहम् उक्तवती, किन्तु सः न इच्छति।
तस्य अस्तु, अहं वार्तां पिता अपि न इच्छति। एवं वा? आम्, तस्य किन्तु तेषां अरुण महोदय तस्य पिता अस्ति न। आमां, अहं तस्य पिता अस्ति, अरुण आम्, महोदय। तम् उक्तवान् अहं तस्य उक्तवती अहं। माता पाठयति तत्र बालकेन्द्रे। अस्तु, अहं आम् वार्तां ताभ्यां तैः सह वार्तां करोमि, वदामि। आम् आं महोदय। किन्तु आयोजनं तेषां केन्द्रे एव अस्ति खलु? आमाम् हा, अरुण महोदयस्य केन्द्रे एव अस्ति। आम्, समीचीनं। वयं तिस्रः पाठे पाठयामः पाठयामः। तत्र। आम्, सम्यक्। पाठयिष्यामः। अस्तु, तर्हि अहं वार्तां करोमि ताभ्यां सह। आं महोदय। 3 गणाः सन्ति। कति बहवः छात्राः सन्ति इति छात्राः सर्वं? आगतवन्तः। सर्वेपि सावर्डे कुर्चडेतः एव वा भिन्नाः छात्राः आम्, सन्ति? आम्, तत्र तत्रस्य अपि अस्ति। काकोडकरस्य महाविद्यालय काकोडकर विद्यालयस्य बहवः छात्राः सन्ति। समीचीनं। पुनः एकवारं वर्गं चालयतु, मासान्ते अहं समीक्षागोष्ठीं स्वीकरोमि, कथं चलति किमिति। तेषां पालकाः सन्ति, तानपि मध्ये मध्ये योजयतु, तेषामपि रुचिः भवतु पठने, तेषामपि किञ्चित् किञ्चित् सहभागः भवतु। तान् पुनः वयं संस्कृतकेन्द्रे वा संस्कृत अध्ययनार्थं सम्भाषणवर्गे अपि योजयामः। स्थानस्य किञ्चित् समस्या भवति। चिन्ता मास्तु, एकदा वयं प्रयत्नं कुर्मः, योजयामः। लघु स्थानविषये पुनः काकोडकर विद्यालये न सम्भवति वा वर्गस्थानं? न तेन ददति न ददति? न ददति। कुञ्चिका एव सर्वं समस्या अस्ति न। अस्तु, पश्यामः। वयं रविवासरे स्वीकरिष्यामः इति चिन्तयामः। अस्तु, एकदा प्रारम्भं कुर्वन्तु, बालकेन्द्रं कथं चलति, कथं तस्य अभिप्रायः अस्ति, छात्राः किं वदन्ति। किन्तु मध्ये विशेषेण वयं पालकान् अपि बोधयामः, योजयामः च। अस्तु, अधुना एकवारं वयं शान्तिमन्त्रेण वर्गं सम्पन्नं कुर्मः। सर्वे गन्तुम् इच्छन्ति? एक मिनिट्। ॐ सर्वे भवन्तु सुखिनः। ॐ सर्वे भवन्तु सुखिनः। सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमः। सभी को सादर नमस्ते। नमो नमः। नमो नमः, धन्यवाद। नमो नमः सर्वेभ्यः। नमो नमः आचार्य। नमो नमः। शुभरात्रिः। धन्यवादः। स्वागतं। नमो नमः। शुभरात्रिः। अस्तु, अक्षय महोदय, अधुना सम्पन्नं करोमि, रेकार्डिङ्ग् चलति। आम् महोदय, नमो नमः। सङ्गणकं पिहितमस्ति। आम्।